एकादशसत्रे अद्य प्रत्यक्षविचारः पाठ्यते। आचार्यः भवति महेश्वरमहाभागः, वेदान्तविभागाध्यक्षः। एतेषां परिचयस्तु भवतामेव समीचीनतया अस्ति। मम वक्तव्ये न्यूनता भवति, यतोहि छात्रान् तथा बोधयन्ति यथा छात्रास्तु शास्त्रार्थविचारे पुरस्कारं प्राप्तवन्तः इति महान् सन्तोषः, तथा पाठयन्ति। अद्य प्रत्यक्षविचारः। करणं विना ज्ञानमेव न भवति। प्रत्यक्षात्मकं ज्ञानं वा भवतु, अमित्यात्मकं ज्ञानं वा भवतु, सर्वस्यापि ज्ञानस्य करणत्वम् अपेक्षते। अतः अद्यतनविचारे प्रत्यक्षविचारे करणं किं भवति, सन्निकर्षः प्रतिविधः, लौकिकसन्निकर्षः अलौकिकसन्निकर्षः इत्यादि विचारः प्रतिपाद्यते। आचार्याः पाठयन्ति। आचार्याणां कलाशालाक्षतः स्वागतं व्याहरामि। श्री गुरुभ्यो नमः। चूडामणि कृत विधुर्वलयी कृत वासुकी भवो भवतु भव्याय लीलातांडव पंडितः। पुरतः आगच्छन्तु छात्राः। दूरे उपविश्यते चेत् सन्निकर्षो न भवति। सन्निकर्षविषये इदानीम् अस्माभिः वक्तव्यमस्ति, अतः सर्वे सन्निकृष्टाः भवन्तु इति। श्री गुरुभ्यो नमः। अस्माकं मुक्तावली कार्यशाला अद्य समाप्यमाना भवति। तत्र उपान्त्यम् इदं पाठनं भवति। तत्र अस्माभिः प्रत्यक्षप्रमाणस्य विषये विचारः क्रियते। अन्ते तु अस्माकम् आचार्याः आगमिष्यन्ति, ते प्रामाण्यवादविषये वदिष्यन्ति। यद्यपि प्रत्यक्षप्रमाणम् आदौ बोध्यते, परन्तु केनापि कारणेन अस्माकं कार्यक्रमे सः अन्ते आगतः। तेन दोषो नास्ति, यतोहि क्रमाः अस्मदधीनाः। एकमेव क्रमं सर्वे परिपालयन्ति इति तु नास्ति। पश्यन्तु, तत्त्वचिन्तामणिः इति ग्रन्थः, सः ग्रन्थः प्रामाण्यवादेन आरब्धः। वस्तुगत्या आरम्भे प्रामाण्यवादः, प्रमाणानां प्रामाण्यं स्वतो वा परतो वा गृह्यते इत्येव आद्यो विचारः। तत्त्वचिन्तामणिः इति स एव ग्रन्थः अस्य सर्वस्यापि ग्रन्थस्य आधारभूतः। अस्माभिस्तु प्रामाण्यवादः अन्ते क्रियते। मणिकारास्तु प्रामाण्यवादम् उक्त्वा अनन्तरं मङ्गलवादः, ईश्वरवादः इत्येवं क्रमेण आरभ्य प्रत्यक्षविचारं कृतवन्तः। वयं तु प्रत्यक्षविचारम् उक्त्वा प्रामाण्यवादम् उक्त्वा उपसंहरामः, तावदेव। विपरीतक्रमः अस्ति। क्रमस्तु यदि चिन्त्यते, तर्कसङ्ग्रहे यः क्रमः तदपेक्षया अत्र अन्यः क्रमः। मुक्तावल्यां तर्कसङ्ग्रहः युष्माकं परिचितः अस्ति। तत्र कथं पश्यन्तु, डैवर्षन् कुत्र जातम् इति ज्ञातव्यं। सप्तपदार्थाः आदौ उक्ताः, अनन्तरं द्रव्याणि उक्तानि, अनन्तरं गुणाः उक्ताः। गुणान् उक्त्वा क्रमेण एकैकस्य गुणस्य लक्षणं वक्तुम् आरब्धं। चक्षुर्मात्रग्राह्यो गुणो रूपम् इत्येवम् आरभ्य बुद्धिपर्यन्तम् आगतम्। सर्वव्यवहारहेतुर्गुणो बुद्धिर्ज्ञानम् इति विलिख्य तद्विधं स्मृतिः अनुभवश्च इत्युक्त्वा अनुभवश्चतुर्विधः इत्युक्त्वा तत्करणमपि चतुर्विधम् इत्यारभ्य प्रमाणानां विचारः कृतः।
वस्तुगत्या सः प्रत्यक्षखण्डः इत्युच्यते। एतावता प्रत्यक्षविषये एव उक्तं वा, अनेके विषयाः उक्ताः, परन्तु प्रत्यक्षप्रमाणम् अन्ते निरूपितम्, अनन्तरम् अनुमानं निरूपितम्, अनन्तरम् उपमानं शब्दखण्डः। एतदनन्तरं किं कृतं, स्मृतिविषये आरब्धम्। यतोहि स्मृतिः अनुभवः इति द्वेधा विभागं कृत्वा अनुभवश्चतुर्विधः इत्युक्त्वा एतावत् प्रासङ्गिकविचारः डैवर्षन् जातमस्ति। अनन्तरं स्मृतिमारभ्य अग्रे ग्रन्थः प्रवृत्तः, अन्ये गुणाः उक्ताः, अनन्तरं कर्म सामान्यं विशेषः समवायः अभावः, ग्रन्थः समाप्तः। एवं तर्कसङ्ग्रहे क्रमः। मुक्तावलीकारेण कथं कृतमस्ति इत्युक्ते एवमेव आदौ सप्तपदार्थाः निर्दिष्टाः। नाम आरम्भे मङ्गलवादः ईश्वरानुमानम्, एतद्वयं मङ्गलश्लोकप्रसङ्गे लिखितं। यतः मङ्गलं कृतं तर्हि मङ्गलस्य किं प्रयोजनम् इत्याशङ्कायां तद्विषये यद् वक्तव्यं तद् लिखितम्। अनन्तरम् ईश्वरवन्दनं कृतमस्ति, ईश्वरे किं प्रमाणम् इत्युक्त्वा तदुक्तम्। अनन्तरं सप्तपदार्थाः निर्दिष्टाः, तत्र लक्षणविचारः आरब्धः। तत्र आदौ एकं प्रकरणम् अस्माभिः त्यक्तं, कानिचित् प्रकरणानि त्यक्तानि अस्मिन् कार्यक्रमे। तत्र साधर्म्यवैधर्म्यप्रकरणम् इत्यस्ति। साधर्म्यं किम् एतेषां पदार्थानां, वैधर्म्यं किं, परस्परं साजात्यं किमस्ति, वैजात्यं किमस्ति इति दीर्घदूरं प्रतिपादनं कृतम्। अनन्तरं द्रव्याणां निरूपणम् आरब्धं। तत्र पृथिवीनिरूपणं, पृथिवीग्रन्थः, जलं, तेजः, वायुः, आकाशः, आत्मा आगतः। यदा आत्मा आगतः, आत्मनः लक्षणं विभुर्बुद्ध्यादिगुणवान् इति कारिका। बुद्धिर्द्वेधा स्मृतिरनुभवश्च इति आत्मनिरूपणप्रसङ्गे प्रथमतः आत्मनः स्वरूपम्, आत्मा शरीरातिरिक्तः अस्ति न वा, आत्मनः विषये एकैकस्य किं मतम् इति कश्चन वादः आत्मवादः इत्युच्यते। सः वादः मध्ये अस्ति। मध्ये अनेके विचाराः प्रसङ्गादागताः, कार्यकारणभावविचारः सर्वमस्ति। एतदनन्तरम् आत्मवादं समाप्य तत्र आत्मनः लक्षणं किमुक्तं, बुद्धिमान् आत्मा। बुद्धिमान् नाम ज्ञानाधिकरणम् आत्मा। ज्ञानं द्विविधं, स्मृतिः अनुभवः इति विभागं कृत्वा अनन्तरम् अनुभवश्चतुष्टयं, प्रत्यक्षानुभवः, अनुमितिः, उपमितिः, शाब्दबोधः इति चतुर्णाम् अनुभवानां तत्करणानां च निरूपणं कर्तव्यम् इत्येवं प्रमाणविचारः आरब्धः। प्रमाणविचारं परिसमाप्य शब्दखण्डपर्यन्तं परिसमाप्य अनन्तरं गुणखण्डः इत्युच्यते। वस्तुगत्या गुणखण्डो नाम कः, अवशिष्टविचारः इत्येव। कथं भवति, द्रव्यनिरूपणप्रसङ्गे पृथिव्यप् तेजो वायु आकाश काल दिग् आत्मा पर्यन्तम् आगत्य खलु अस्ति, तत्र वयं तिष्ठामः इदानीम्। अनन्तरम् आत्मनिरूपणप्रसङ्गे इदं सर्वम् उक्तं, शब्दखण्डपर्यन्तम् आत्मनिरूपणमेव, शब्दखण्डपर्यन्तम् आत्मलक्षणनिरूपणमेव। शब्दखण्डं परिसमाप्य अनन्तरं किं प्रकरणमस्ति इति पश्यन्तु, मनोनिरूपणमिति। तत् कथम् आगतम् इत्युक्ते आत्मनिरूपणम् इदानीं समाप्तम्। आत्ममनांसि इति मनः अन्तिमं द्रव्यं, मनोनिरूपणम् इति कृतम्। अनन्तरं किमस्ति नाम स्मृतिनिरूपणम्, अनन्तरं मनोनिरूपणम्। यतः अनुभवः निरूपितः एतावता, अनन्तरं स्मृतिः निरूप्यते, अनन्तरं मनः निरूप्यते। एतावता द्रव्यनिरूपणं परिसमाप्य इतः परं गुणखण्डः इति कश्चन खण्डः। तत्र गुणाः निरूपिताः, अवशिष्टाः अपि केचन विषयाः निरूपिताः। अनन्तरम् अन्ते ह्यः उक्तं खलु विधिवादः, स सर्वोपि अन्ते वर्तते। एवं रीत्या मुक्तावलीग्रन्थस्य क्रमः। केवलं पञ्चनिमेषपर्यन्तं मया क्रमविषये उक्तं तावदेव। इदानीम् अस्माकं प्रकृतं विषयं, यस्मिन् विषये मया व्याख्यानं कर्तव्यं तस्य आरम्भः कर्तव्यः। मया कुत्र व्याख्यानं कर्तव्यं, प्रत्यक्षप्रमाणं, प्रत्यक्षप्रमा, एतद्वयं बोधनीयमस्ति। प्रत्यक्षज्ञानं नाम किम् इति पृष्टे किं लक्षणमुच्यते, इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम्। इदं प्रत्यक्षप्रमायाः लक्षणं वा अथवा प्रत्यक्षभ्रमस्य लक्षणं वा, किं वदन्तु। युष्माभिः सहकारः कर्तव्यः। अहमेव सर्वदा वदामि इति न चिन्तयन्तु, अहं मध्ये मध्ये वदामि, भवन्तः अपि वदन्ति।
इदम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति प्रत्यक्षप्रमायाः लक्षणं वा प्रत्यक्षभ्रमस्य लक्षणं वा उभयसाधारणमिति वक्तव्यम्। यतोहि भ्रमोऽपि इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं भवति, परन्तु प्रत्यक्षप्रमायाः लक्षणं किम् इति पृष्टे तत्र इतोपि दलं निवेशनीयम्। इन्द्रियार्थसन्निकर्षजन्यत्वे सति तद्वति तत्प्रकारको अनुभवः इति प्रमास्वरूपं तत्र प्रवेशनीयम्, अन्यथा तत् प्रमायाः लक्षणम् इति नास्ति। एवं च भ्रमोऽपि इन्द्रियार्थसन्निकर्षजन्यः। भ्रमस्थले अर्थेन सह सन्निकर्षो नास्ति इति न ज्ञातव्यं। वदामि, पश्यन्तु, प्रथमतः लक्षणं श्रुतं चेत् समन्वयः कर्तव्यः। समन्वयः क्रियताम् इति पृच्छन्ति। समन्वयं कुर्वन्तु। इन्द्रिय अर्थ सन्निकर्षजन्यं ज्ञानम् इदं वर्तते। इयं कूपी इति ज्ञानं जायते। इन्द्रियमस्ति चक्षुरिन्द्रियम्, अर्थः वर्तते पदार्थः पुरतः अस्ति। इन्द्रियस्य अर्थेन सह सन्निकर्षो भवति। सन्निकर्षो नाम सम्बन्धः, कश्चन सम्बन्धः, काण्टाक्ट् इत्युच्यते खलु। इन्द्रिय अर्थ सन्निकर्षः। अयं सन्निकर्षो न भवति चेत् इदं ज्ञानं न जायते। तर्हि इन्द्रियार्थसन्निकर्षजन्यत्वम्, अर्थः अयम्, इन्द्रियमिदम्, इन्द्रियार्थसन्निकर्षजन्यत्वं ज्ञाने अस्ति, ज्ञानत्वं च ज्ञाने अस्ति। अतः इन्द्रियार्थसन्निकर्षजन्यत्वे सति ज्ञानत्वम् इत्येवं रूपेण लक्षणं वयं वदामः। अयं कश्चन भ्रमः इति चिन्तयन्तु। मम इदं दृष्ट्वा अयं घटः इति भ्रमो जातः। तत्र का स्थितिः? घटः नैयायिकमतरीत्या घटः अन्यत्र कुत्रचित् अस्ति, सः घटः अत्र भासते इति वक्तव्यं। तर्हि अन्यत्र विद्यमानेन घटेन सह सन्निकर्षः अस्ति वा? अस्ति, अस्ति, नैयायिकमते अस्ति। एतदर्थमेव अलौकिकसन्निकर्षः इति कश्चन सन्निकर्षः अद्य मया वक्तव्यः अस्ति। अतः अलौकिकसन्निकर्षो वर्तते, अन्यत्र विद्यमानेन घटेन सह अपि सन्निकर्षो वर्तते। एवञ्च भ्रमोऽपि इन्द्रिय अर्थसन्निकर्षजन्यं ज्ञानमेव इति तु न विस्मर्तव्यम्। एवञ्च इन्द्रियस्य अर्थेन सह सन्निकर्षो वर्तते इति कृत्वा उत्पद्यमानं ज्ञानं प्रमा भवति इति न। भ्रमस्थलेपि अर्थेन सह सन्निकर्षः अस्ति। कथम् इति अनन्तरं वक्ष्यते। अस्ति इति प्रथमतः जानन्तु। तर्हि अर्थेन सह सन्निकर्षोऽपि अस्ति चेत् कथं भ्रमः इति चेत् पुरतो नास्ति। अयं घटः इति खलु जायते, अयं घटो वा? नास्ति, अन्यत्र वर्तते। परन्तु अन्यत्र वर्तमानेन घटेन सह अपि लौकिकसन्निकर्षो नास्ति, अलौकिकसन्निकर्षः इति कश्चन सन्निकर्षः वक्ष्यते। सः सन्निकर्षः अस्ति। एवञ्च मया उक्तं लक्षणं किमस्ति? इन्द्रिय अर्थ सन्निकर्षजन्यं ज्ञानम् इति इदं लक्षणं प्रमाप्रत्यक्षेऽप्यस्ति, भ्रमप्रत्यक्षेऽप्यस्ति। तस्मात् भ्रमप्रमासाधारणम् इदं लक्षणम् इति वक्तव्यम्। एवं शास्त्रभाषा भवति। भ्रमप्रमासाधारणम् इदं लक्षणं, केवलं प्रमायाः इति न। युष्माभिः प्रमायाः लक्षणं वक्तव्यं चेत् किं कर्तव्यं? ज्ञानम् इत्यत्र तद्वति तत्प्रकारकत्वम् इति योजनीयम्, अनुभवत्वम् इति च योजनीयम् इति अस्ति। अस्तु, इदानीं लक्षणस्य समन्वयः कृतश्चेत् तदनन्तरं किं पृच्छन्ति? दलकृत्यं पृच्छन्ति। अत्र कति दलानि सन्ति? इन्द्रियार्थसन्निकर्षजन्यत्वं, ज्ञानत्वम् इति दलद्वयमस्ति। तत्र कथं वदामः? इन्द्रियार्थसन्निकर्षजन्यत्वम् इत्येतावन्मात्रोक्तौ कुत्र अतिव्याप्तिः? अतिव्याप्तिः, अव्याप्तिः, असम्भवः सर्वं ज्ञातव्यं पूर्वमेव। इन्द्रियार्थसन्निकर्षजन्यत्वं प्रत्यक्षज्ञानस्य लक्षणम् इत्युक्ते किं भवति? प्रसिद्धं तत्र इन्द्रियार्थसन्निकर्षध्वंसे अतिव्याप्तिः। एतत् सर्वं बालकैः पठ्यते। इन्द्रियार्थसन्निकर्षध्वंसः, ध्वंसो नाम नाशः। ध्वंसं प्रति प्रतियोगिनः कारणत्वम् इति कश्चन नियमः। पश्यन्तु, अयं पदार्थः अस्ति, अस्य ध्वंसः कर्तव्यश्चेत् इदं विना भवति वा? एतद् विना अस्य ध्वंसः भवति वा?
तर्हि एतस्य ध्वंसः कर्तव्यश्चेत् प्रथमतः एतदपेक्षते खलु। मया पुस्तकस्य ध्वंसः कर्तव्यः, तर्हि पुस्तकम् अपेक्षते। तस्मात् ध्वंसोऽपि यस्य ध्वंसः भवति तस्मात् जायते। ध्वंसः प्रतियोगिनः सकाशात् जायते इति उच्यते। तस्मात् प्रतियोगी ध्वंसं प्रति प्रतियोगिनः कारणत्वं। प्रतियोगी नाम यस्य ध्वंसः सः तस्य प्रतियोगी। इदानीं जातम् इन्द्रियार्थसन्निकर्षजन्यत्वम् इत्युक्ते इन्द्रियार्थसन्निकर्षो नाम कश्चन सम्बन्धः। सः सम्बन्धः नित्यो नास्ति, सः नश्यति। तर्हि तस्य इन्द्रियार्थसन्निकर्षध्वंसं प्रति इन्द्रियार्थसन्निकर्षस्य कारणत्वमस्ति। तस्मात् इन्द्रियार्थसन्निकर्षजन्यत्वं कुत्र अस्ति? इन्द्रियार्थसन्निकर्षध्वंसेऽप्यस्ति। अतः तत्र अतिव्याप्तिः। तद्वारणाय ज्ञानत्वम् इति निवेशनीयम्। ज्ञानत्वम् इत्येतावन्मात्रं लक्षणम् उच्यते चेत् ज्ञानत्वं प्रत्यक्षज्ञानेऽप्यस्ति, अनुमितौ अपि अस्ति, उपमितौ अपि अस्ति, शाब्दबोधे अपि अस्ति, स्मृतौ अपि अस्ति, बहुत्र अस्ति। अतः तत्र सर्वत्र अतिव्याप्तिः। अस्माभिः प्रत्यक्षज्ञानस्य खलु लक्षणम् उच्यते, अतः अन्यत्र लक्षणं न गच्छेत्। तदर्थं ज्ञानत्वम् इति निवेशितम्। एतावता लक्षणं निरूपितम्। इतः परं तत्र सन्निकर्षविषये केचन अंशाः वक्तव्याः। तत्र मम पाठभागस्तु 58 आरभ्य 58 कारिकाम् आरभ्य अस्ति। मया 59th आरभ्य इदानीम् आरम्भे उच्यते। अस्माकं पाठस्य विभागद्वयमस्ति। चायपान अनन्तरकालः तत्र ज्ञानलक्षणा प्रत्यासक्ति अलौकिकसन्निकर्षविषये उच्यते। प्रथमभागे तु लौकिकसन्निकर्षविषये उच्यते। तत्र आदौ इमां कारिकां स्वीकुर्वन्तु 59th। ततः आरभ्य सन्निकर्षाणां निरूपणं प्रथमतः कुर्मः, किञ्चित् सौकर्यं भवति निरूपणे। सन्निकर्षो नाम कः? इदानीम् उक्तम्, इन्द्रियस्य अर्थस्य च यः सम्बन्धः सः सन्निकर्षः इत्युच्यते। सः कतिविधः? षड्विधः इति युष्माभिः तर्कसङ्ग्रहे पठितमस्ति। इतोपि 3 सन्निकर्षाः वर्तन्ते, अलौकिकसन्निकर्षाः इति अत्र निरूपणं करिष्यते। प्रथमतः लौकिकसन्निकर्षाणां परीक्षां कुर्मः। तत्र कारिकाः एवं वर्तन्ते। विषयेन्द्रियसम्बन्धो व्यापारः सोऽपि षड्विधः। तत्र भवन्तः वदन्तु प्रथमतः के लौकिकसन्निकर्षाः? तर्कसङ्ग्रहं पठित्वैव आगताः, तर्हि वदन्तु के सन्निकर्षाः? लौकिकसन्निकर्षाः के? संयोगः, संयुक्तसमवायः, समवेतसमवायः, विशेषणविशेषः। किमर्थम् एवं षड्विधाः सन्निकर्षाः कल्पिताः? तस्य अपेक्षा का? एक एव सन्निकर्षः भवतु, सर्वत्र संयोगः अस्तु। अयं कश्चन पदार्थः, अनेन सह चक्षुषः संयोगः अस्ति। चक्षुषः संयोगः अस्ति वा? प्रथमतः तद् ज्ञातव्यं। चक्षुरिन्द्रियम् अत्र किल अस्ति? चक्षुरिन्द्रियम् अत्र अस्ति, इयम् अत्र अस्ति। चक्षुरिन्द्रियस्य अनेन सह संयोगः कथं भवति? इदानीं पश्यन्तु, हस्तः वर्तते। हस्तः इदानीं हस्तेन सह संयोगः अस्ति, इदानीं नास्ति। एवं चक्षुरिन्द्रियेण संयोगः अपेक्षते चेत् चक्षुरिन्द्रियम् अत्र आगच्छति इति वक्तव्यं नास्ति वा? तर्हि इदम् अत्र आगच्छति वा? तर्हि कथं? किं किं? का रश्मिः? एवं पश्यन्तु, चक्षुरिन्द्रियस्यैव सम्बन्धः वक्तव्यः। चक्षुरिन्द्रियमेव एका रश्मिः। चक्षुरिन्द्रियं नाम किम्? इदं यद् दृश्यते तन्न तेजः, तेजोरूपं। तेजः इत्येव अस्य गोलकस्य। इदं किं दृश्यमानं किमस्ति? तद् गोलकं। दृश्यमानं यदस्ति तत् गोलकम् इत्युच्यते। सर्वत्र एवमेव। तर्हि गोलकं न गच्छति, तत्र तेजः वर्तते। तत् तेजः गच्छति इति ज्ञातव्यम्। इतः अत्रापि अस्ति, इतः कूपीपर्यन्तं गच्छति। तेजः इत्येकं द्रव्यम्, इदमपि द्रव्यं। द्रव्ययोः सम्बन्धः संयोगः इति नियमः। संयोगः इति सम्बन्धः अस्ति खलु, तत्र कश्चन नियमः अस्ति, द्रव्ययोरेव संयोगः इति। द्रव्ययोरेव संयोगः, द्रव्यस्य गुणस्य च संयोगो न भवति। चक्षुरिन्द्रियं द्रव्यं भवति खलु, भवति खलु। तेजः इत्युक्तं, तेजः इत्येकं द्रव्यम्, इदमपि द्रव्यम्, अनयोः संयोगः भवति जातं। तर्हि
चक्षुरिन्द्रियस्य विषयस्य संयोगो भवति इत्युक्ते चक्षुरिन्द्रियं तेजः इतः आगत्य अत्र आगच्छति इति ज्ञातव्यं। संयोगो जातः, अस्य प्रत्यक्षं भवति। समीचीनम्। इतः परम् अत्र इदानीं हरितवर्णः वर्तते अस्मिन्, अस्य प्रत्यक्षम् अपेक्षते। संयोगः भवति वा? न भवति। यतोहि मया इदानीमेव उक्तं हरितवर्णो नाम गुणः, न तु द्रव्यं। द्रव्ययोरेव संयोगो भवति। तर्हि चक्षुरिन्द्रियं द्रव्यं चेत् हरितवर्णेन सह संयोगो न भवति। तर्हि अन्यः कश्चन सम्बन्धः वक्तव्यः। कः सम्बन्धः? समवायो न, संयुक्तसमवायः। इतः आरभ्य एतावत्पर्यन्तम् आगन्तव्यं भोः। इतः आरभ्य अस्माकं ग्राह्यः यः विषयः तावत्पर्यन्तम् आगन्तव्यं। हरितवर्णपर्यन्तं सम्बन्धो वक्तव्यः, काण्टाक्ट् वक्तव्यं। किमस्ति? चक्षुरिन्द्रियसंयुक्तसमवायः। चक्षुरिन्द्रियसंयुक्ता भवति कूपी, तत्र समवायेन वर्णः रूपं वर्तते। तर्हि संयुक्तसमवायः इति आगतम्। इतः परं हरितवर्णे किमस्ति? रूपत्वं, हरितत्वम् अस्ति। हरितत्वम् अस्ति, तत् किं? जातिः। तर्हि किं जातम्? इतोपि एकं योजनीयं। संयोगः प्लस् समवायः प्लस् समवायः। यतोहि संयोगः अत्र अस्ति, अत्र हरितवर्णः अस्ति समवायेन, तत्र हरितवर्णे हरितत्वमस्ति समवायेन। तर्हि संयुक्तसमवेतसमवायः, संयुक्तसमवायसमवायः इति न वक्तव्यं। संयुक्ते समवेतं, समवेते समवायः। एवं रीत्या संयुक्तसमवेतसमवायः इति पर्यन्तम् आगतं, जातं। तावदेव अपेक्षते। इतः परम् एवञ्च संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः, अनन्तरं समवायः। तत् किमर्थं? शब्दसाक्षात्कारे तत्र इदं सर्वं नोपयुज्यते वा? न उपयुज्यते। किमर्थम् इत्युक्ते श्रोत्रेन्द्रियं नाम आकाशः। श्रोत्रेन्द्रियस्य स्वरूपं किम् इति पृष्टे कर्णषष्कुली इति अस्ति अस्य अन्तः, एवं रूपेण वर्तते। तेन परिच्छिन्नः यः आकाशः, सः आकाश एव श्रोत्रेन्द्रियम्। तर्हि आकाशे शब्दस्य कः सम्बन्धः? समवायसम्बन्धः। आकाशे शब्दः समवायसम्बन्धेन अस्ति, तस्मात् समवायः इति पर्याप्तम्। संयोगः, साक्षात् संयोगः अस्ति। अन्तः किमर्थं संयोगो नास्ति? अन्तः हस्तस्य संयोगो नास्ति, चक्षुरिन्द्रियस्य संयोगो वर्तते। सः महोदयः किं पृच्छति? पश्यन्तु, कूप्या सह खलु चक्षुरिन्द्रियस्य संयोगो भवति, जलेन सह नास्ति इति। अस्ति इति वदामि। इदं ट्रान्स्पेरेण्ट् वर्तते। ट्रान्स्पेरेण्ट् वर्तते इत्यस्य कोऽर्थः? तेजः एतद्वारा गच्छति। तर्हि इयं कूपी जलेन सह सम्बन्धं प्राप्तुं प्रतिबन्धिका न इति ज्ञातव्यं। भित्तिरस्ति चेत् तस्य पृष्ठतः विद्यमानेन सह संयोगो न भवति। अतः चक्षुरिन्द्रियं नाम अत एव तेजः। तेजः पदार्थस्य जलेन सह साक्षात् संयोगः अस्ति। अतः संयोगे एव वक्तुं शक्यते, क्लेशो नास्ति। परम्परासम्बन्धो नापेक्षते। एवञ्च जातं समवायसम्बन्धः। तत्र शब्दस्य ग्रहणे समवायसम्बन्धः कुतः इत्युक्ते श्रोत्रेन्द्रियमेव आकाशरूपं वर्तते, आकाशे शब्दस्य समवायसम्बन्धः अस्ति, तस्मात् समवायसम्बन्धः इति पर्याप्तं। शब्दे विद्यमानं शब्दत्वं गृहीतव्यं चेत् समवेतसमवायः इति। अग्रे आगच्छन्तु। किमर्थं दूरे? अग्रे आगच्छन्तु, सर्वेपि अग्रे आगच्छन्तु। किमर्थं दूरे उपविशन्ति न जानामि। मया उक्तं खलु सन्निकर्षो नास्ति। सन्निकर्षं विना सन्निकर्षः कथं पाठयितुं शक्यः? सत्यं। तत् श्रोत्रेन्द्रियं न शक्यते। यतोहि तत्र नासिका इति अन्यः पदार्थः वर्तते, द्रव्यं वर्तते। नासिका इत्युक्ते पार्थिवपदार्थः, घ्राणेन्द्रियं पार्थिवम्। एवं वा? प्रश्नः कः इत्युक्ते यथा कर्णषष्कुल्यवच्छिन्नम् आकाशं श्रोत्रेन्द्रियम् इत्युक्तं, तद्वदेव घ्राणेन्द्रियावत् नासिकावच्छिन्नम् आकाशं घ्राणेन्द्रियं, चक्षुरिन्द्रियावच्छिन्नम् आकाशं चक्षुरिन्द्रियं, नेत्रगोलक विद्यमानम् आकाशं चक्षुरिन्द्रियं। सर्वत्र आकाशम् इत्येव भवतु लाघवेन इति महोदयस्य प्रश्नः। एवं नास्ति।
तत्र मुक्तावल्यामेव सः विचारो वर्तते एकैकमपि इन्द्रियम् एकैकस्य भूतस्य कार्यं वर्तते परिशेषन्यायेन अन्ततो गत्वा चक्षु श्रोत्रेन्द्रियम् आकाशरूपम् इति किमर्थं कल्पितम् इत्यत्र विचारः अस्ति सः विचारः अस्माभिः न पाठितः परिशेषन्यायेन इत्युच्यते तत्र अन्यापि काचन युक्तिरुक्ता अनुमानादिकम् उक्तं घ्राणेन्द्रियं पार्थिवं रसनेन्द्रियं जलीयं रसाभिव्यञ्जकत्वात् एवं रूपेण अनुमानानि वर्तन्ते त्वगिन्द्रियं वायवीयं अंगसंगी शैत्याभिव्यंजक व्यजनपवनवत् इत्यादिकं तत्र वर्तते एवञ्च एकैकस्य इन्द्रियस्य किमात्मकत्वम् इति विचारः पूर्वमेव गतः इन्द्रियस्वरूपविचारः जातः तस्मात् तत्रैव पठनीयं तदा ज्ञायते एवञ्च श्रोत्रेन्द्रियमेव आकाशरूपम् इति कल्पितम् इतः आकाशस्य गुणः शब्दः इति कृत्वा तथा कल्पनं कृतमस्ति एवञ्च तत्र समवायसम्बन्धः इति जातम् इतः परम् अभावस्य ग्रहणाय कः सम्बन्धः विशेषणविशेष्यभावः इति तस्मिन् विषये मया किमपि व्याख्यानं न क्रियते यतोहि ह्यः एव आचार्यैः सः विषयः निरूपितः इदानीं तत् मास्तु किम् अतिरूप अतिशब्दः इत्युक्ते न भवति यदा योग्यता नास्ति इत्येव वक्तव्यं यतः विद्यते इति कृत्वा पश्यन्तु अत्यन्तं तत्र शब्दस्य श्रवणयोग्यता नियम्यते एतावन् अपेक्षते एतदपेक्षया अधिकं न शक्यते इति स्वरूपयोग्यता इति काचन अस्ति सा नियम्यते अस्माभिः न केवलं शब्दस्य रूपस्यापि तथैव रूपं नाम इदानीं वस्तु किञ्चित् द्रष्टव्यं चेत् एतावता दृश्यते इतोपि अग्रे चक्षुरिन्द्रियस्य स्पर्शः जातश्चेत् अत्र आगत्य स्थापितं चेत् नैव किमिति द्रष्टुं न शक्यते तर्हि यन्त्रद्वारा यन्त्रस्तु किं करोति योग्यतां सम्पादयति चक्षुरिन्द्रियस्य स्वाभाविकी योग्यता नास्ति इत्येव चक्षुरिन्द्रियस्य स्वाभाविक्यां योग्यतायाम् अविद्यमान योग्यता नास्ति इत्युक्ते कोऽर्थः इदम् एकं निरूपितं योग्यता अस्ति वा न वा इति कथं ज्ञातव्यं तत्र इदानीं पश्यतु कश्चित् अल्पमेव कस्यचित् चक्षुरिन्द्रियं तथा कार्यं न करोति इति कृत्वा तेन न दृश्यते इति कृत्वा तत् चक्षुरिन्द्रियस्य योग्यं न इति वक्तुं शक्यते वा अन्येन दृश्यते अस्माभिः यत् न दृश्यते तत् मार्जारैः दृश्यते एवं वर्तते एवञ्च चक्षुरिन्द्रियस्यैव अनेकविधं सामर्थ्यमस्ति इति इदानीं ज्ञातुं शक्यते वस्तुनस्तु वस्तु ग्रहीतुं योग्यमेव परन्तु अस्माकं चक्षुरिन्द्रियस्य पाटवं न्यूनम् अधिकं वा भवति यदा यन्त्रसाहाय्यं भवति तदा इदं चक्षुरिन्द्रियस्य पाटवं वर्धयति यन्त्रम् इति मैक्रोस्कोप् द्वारा दृश्यते इति उच्यते खलु तत्र सर्वत्र विषयस्य दर्शनयोग्यता तु अस्ति विषयस्य दर्शनयोग्यता अस्ति चक्षुरिन्द्रियस्य पाटवं न्यूनम् अधिकं च स्यात् तावदेव तत्तु वर्धयितुं शक्यते न्यूनीकर्तुं शक्यते सर्वं भवति इदानीम् उपनेत्रेण किं क्रियते पाटवं वर्धयितुमेव इदम् उपयुज्यते एतत् सर्वम् अङ्गीक्रियते संयोगो भवति सन्निकर्षमात्रेण सर्वं प्रत्यक्षं भवति इति नास्ति इन्द्रियस्य सन्निकर्षः कालेन सह अपि अस्ति आत्मना सह अपि अस्ति दिशा सह अपि अस्ति परन्तु तत्सर्वं प्रत्यक्षं न तत्र कारणं किम् इति पृष्टे इन्द्रियसन्निकर्षमात्रेण सर्वं प्रत्यक्षं भवति इति न प्रत्यक्षज्ञानस्य जननाय अन्यापि सामग्री अपेक्षते महत्त्वम् अपेक्षते उद्भूतरूपवत्वम् अपेक्षते चक्षुरिन्द्रियेण द्रष्टुम् एवमेव त्वगिन्द्रियेण द्रष्टुम् एवं व्यवस्था अपेक्षते श्रोत्रेन्द्रियेण श्रोतुं सर्वत्र नियमाः वर्तन्ते तान् नियमान् यदि पश्यामः तर्हि सर्वत्र व्यवस्था लभ्यते इत्येव स्थितिः इदानीं सा व्यवस्था कथं कर्तव्या इत्येव ग्रन्थे विचारः क्रियते किञ्चित् पठामि विषयेन्द्रियसम्बन्धो व्यापारः सोऽपि षड्विधः द्रव्यग्रहस्तु संयोगात् द्रव्यग्रहस्तु संयोगसम्बन्धेन सन्निकर्षेण भवति अनन्तरं समवायतः द्रव्येषु समवेतानां पदार्थानां प्रत्यक्षं
संयुक्तसमवायतः भवति, संयुक्तसमवायरूपेण सन्निकर्षेण भवति। अनन्तरं तथा तत्समवायतः तत्रापि समवेतानां, कारिकायाम् अर्धमत्र अस्ति अर्धमत्र अस्ति। द्रव्ये समवेतं द्रव्यमेव भवति चेत् नापेक्षते। एवम् अवयवेषु समवेतम् अवयवी। एवमेवं संयोगः एव पर्याप्तः। द्रव्ये समवेतं चेदपि संयोगः पर्याप्तः। कपाले समवेतं घटं द्रष्टुं साक्षादेव संयोगः कर्तुं शक्यते खलु, तत्र परम्परयापि नापेक्षते, साक्षादेव संयोगः अस्ति। इदं कारिकायां सामान्यनिर्देशः इत्येव, तस्य सर्वस्यापि परिष्कारः अपेक्षते। संयुक्तसमवायतः द्रव्येषु समवेतानां, तत्र कोमा कर्तव्या। अनन्तरं तथा तत्समवायतः तत्रापि समवेतानां, तत्रापि समवेतानां पदार्थानां तत्समवायतः ग्रहणम् इत्युक्ते संयुक्तसमवेतसमवायेन। अनन्तरं शब्दस्य समवायतः, शब्दस्य प्रत्यक्षं समवायसन्निकर्षेण भवति। तद्वृत्तीनां समवेतसमवायेन तु ग्रहः। शब्दवृत्तयः ये भवन्ति, शब्दत्वम् इत्यादिकं, शब्दत्वं सत्ताजातिः भवति खलु, तेषां समवेतसमवायसन्निकर्षेण ग्रहः। प्रत्यक्षं समवायस्य विशेषणतया भवेत्, विशेषणतया तद्वद् अभावानां ग्रहो भवेत्। तत्र समवायः इति कश्चन पदार्थः अस्ति, द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः इति। समवायः इति कश्चन सम्बन्धः। समवायः प्रत्यक्षीकर्तुं शक्यते इति केचन वदन्ति प्राचीनाः, केचन न इति वदन्ति, उभयतापि अस्ति। यदि प्रत्यक्षीकर्तुं शक्यते तर्हि तत्र कः सन्निकर्षः इति पृष्टे, यथा अभावस्य ग्रहणाय विशेषणविशेष्यभावः इति उच्यते, स एव समवायस्यापि ग्रहणाय सन्निकर्षः। प्रत्यक्षं समवायस्य विशेषणतया भवेत्, विशेषणतया तद्वदभावानां ग्रहो भवेत्। यदि स्यात् उपलभ्येत इत्येवं यत्र प्रसज्यते, अस्य व्याख्यानं पूर्वमेव जातम्। इदानीं ग्रन्थं पश्यामः। विषयेन्द्रियेति, अत्र सरल एव विषयः, परन्तु वेगेन पठितुं शक्यते। महान् ग्रन्थः भागः अस्ति, वेगेनैव अस्माभिः पठनीयं, श्रद्धया उपवेष्टव्यं, तदा अस्माभिः ज्ञातुं शक्यते। फलके लेखनं यदि क्रियते तर्हि समयो गच्छति इति मत्वा न क्रियते, सर्वम् अन्तः अस्माभिः द्रष्टव्यं। संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः, एवम् अन्तः कल्पनं कर्तव्यं। विषयेन्द्रियेति व्यापारः सन्निकर्षः, व्यापारो नाम सन्निकर्षः इत्यर्थः। अत्र सन्निकर्षः विवक्षितः, संयोगः इति सन्निकर्षः, सः व्यापारोऽपि भवति। षड्विधं सन्निकर्षम् उदाहरणद्वारा प्रदर्शयति द्रव्यग्रहे इति। षड्विधं सन्निकर्षं प्रदर्शयति। द्रव्यप्रत्यक्षम् इन्द्रियसंयोगजन्यम् इति लिखितं। द्रव्यप्रत्यक्षम् इन्द्रियसंयोगजन्यं, पूर्वमेव मया प्रदर्शितम्। इदं द्रव्यम्, अस्य प्रत्यक्षम् इन्द्रियसंयोगेन जायते, समीचीनं। द्रव्यप्रत्यक्षम् इन्द्रियसंयोगजन्यं, द्रव्यसमवेतप्रत्यक्षम् इन्द्रियसंयुक्तसमवायजन्यं। द्रव्यसमवेतं यदस्ति गुणादिकं, तस्य प्रत्यक्षम् इन्द्रियसंयुक्तसमवायजन्यम्, इन्द्रियसंयुक्तसमवायः तत्र सन्निकर्षः। एवम् अग्रेपि सर्वत्र एवं द्रष्टव्यम्। परन्तु इदानीं किमुक्तं, कश्चन कार्यकारणभावः उक्तः। समवायस्य जन्यत्वं नास्ति, तर्हि इन्द्रियसन्निकर्षः सः इति कथं वक्तुं शक्यते इति प्रश्नः उपविशन्तु। अत एव अत्र प्रश्नः कः क्रियते इत्युक्ते, व्यापारत्वं कथम् इति प्रष्टव्यं। वस्तुगत्या समवायस्तु सन्निकर्षो भवति, सन्निकर्षो नाम कश्चन सम्बन्धः इत्येव, परन्तु सः सन्निकर्षः व्यापारः इति यदा उच्यते तदा व्यापारस्य लक्षणं तत्र योजनीयं। किं नाम व्यापारत्वं? तज्जन्यत्वे सति तज्जन्यजनकत्वं। यथा चक्रभ्रमणं व्यापारः इत्युच्यते, दण्डजन्यत्वे सति दण्डजन्यघटजनकत्वं चक्रभ्रमणे अस्ति, समन्वयः क्रियते। तद्वत् इन्द्रियसंयोगः अनेन सह जायते, अयं व्यापारः इति वक्तव्यं।
कथं वक्तुं शक्यते इन्द्रियजन्यत्वम् अस्मिन् संयोगे अस्ति इन्द्रियजन्य प्रत्यक्षजनकत्वं च अस्मिन् संयोगे अस्ति तस्मात् इन्द्रियसन्निकर्षः व्यापारः इति वक्तव्यं परन्तु एवं सर्वत्र वक्तुं न शक्यते इति चोद्यं कुतः यत्र समवायसन्निकर्षो भवति समवायस्तु नित्यः इति उच्यते समवायः नित्यः इति मतं तर्हि इन्द्रियजन्यत्वं समवाये अस्ति वा नास्ति तस्मात् इन्द्रियजन्यत्वे सति इति एवं व्यापारत्वं कथं वक्तुं शक्यते इति प्रश्नः इति इयं शङ्का न्यायबोधनीकारैरेव उल्लिखिता वर्तते तत्र द्वेधा अस्माभिः समाधानं वक्तुं शक्यं यदि वा समवायस्य जन्यत्वं ये स्वीकुर्वन्ति तेषां मतं स्वीकुर्मः तर्हि क्लेशो नास्ति समवायः जन्यः प्रत्यक्षयोग्यश्च इति एकं मतमस्ति तद्वा स्वीकर्तव्यम् अथवा सः व्यापारो मास्तु सन्निकर्ष एव केवलं व्यापारस्तु अन्यः एवं कर्तुं शक्यते सर्वत्रापि मनस्संयोग एव व्यापारः सर्वत्र इन्द्रियेण करणेन प्रत्यक्षज्ञाने जननीये कः व्यापारः इति पृष्टे इन्द्रियमनस्संयोगो व्यापारः इति उच्यताम् न्यायबोधनीकाराणां समाधानमिदं तत्र च इन्द्रियमनस्संयोगः जायते इन्द्रियजन्यः इति वक्तुं शक्यते क्लेशः एव नास्ति सर्वत्र व्यापारः स एव व्यापार एव सन्निकर्षः इति न सन्निकर्षस्तु अन्यः वर्तते अत एव उक्तम् अत्र व्यापारशब्देन सन्निकर्षः उक्तः इति विषयेन्द्रियसम्बन्धो व्यापारः दिनकरीये तथैव व्याख्यातं विषयेन्द्रियसम्बन्धो व्यापारः इत्युक्तं खलु अत्र व्यापारः सन्निकर्षः इति मुक्तावल्यां लिखितं किमर्थं लिखितम् इत्युक्ते व्यापारशब्देन अत्र तज्जन्यत्वे सति तज्जन्यजनकत्वरूपः व्यापारो न विवक्षितः यदि विवक्षितः स्यात् सर्वत्र समन्वयो न भवति अतः व्यापारः इत्युक्तं परन्तु सन्निकर्षः इत्येव अभिप्रायः व्यापारस्तु अन्ये एव वक्तव्यः इति मुक्तावलीकाराणाम् आशयः इति दिनकरीये लिखितं तस्मात् इदमेव वक्तव्यम् एवञ्च व्यापारः अन्यो भवतु अयं च सन्निकर्षः मया अयं ग्रन्थभागः कियद्दूरं समापयितुं शक्यते इति न ज्ञायते यावत् इदं सेशन् यावत्पर्यन्तं समाप्यते तावत्पर्यन्तम् उच्यते पश्यामः व्यापारः सन्निकर्षः कथम् उक्तम् अनन्तरं द्रव्यप्रत्यक्षम् इन्द्रियसंयोगजन्यं द्रव्यसमवेतप्रत्यक्षम् इन्द्रियसंयुक्तसमवायजन्यम् एवम् उक्तं कश्चन कार्यकारणभावः उच्यते कः कार्यकारणभावः पश्यन्तु कार्यकारणभावं वक्तुं यत्नः कर्तव्यः युष्माभिः अभ्यासः कर्तव्यः ग्रन्थपङ्क्तिः एवं भवति परन्तु अस्माभिः स्वकीयभाषया वक्तव्यं द्रव्यप्रत्यक्षम् इन्द्रियसंयोगजन्यम् इति पङ्क्तिरस्ति अस्य व्याख्यानं कथं क्रियते द्रव्यप्रत्यक्षं प्रति इन्द्रियसंयोगः कारणम् इति वक्तव्यं कार्यकारणभावः कः इति पृष्टे द्रव्यप्रत्यक्षं प्रति इन्द्रियसंयोगः कारणम् इति वक्तव्यम् इति सामान्यतः इतोपि तत्र कश्चन निष्कर्षः कर्तव्यः केन सम्बन्धेन इति योजयित्वा उच्यते विषयतासम्बन्धेन द्रव्यप्रत्यक्षं प्रति समवायसम्बन्धेन इन्द्रियसंयोगः कारणम् इति वक्तव्यं विषयतासम्बन्धेन द्रव्यप्रत्यक्षं द्रव्ये जायते तत्र समवायसम्बन्धेन इन्द्रियसंयोगः कारणम् इन्द्रियसंयोगः समवायेन अत्र अस्ति कारणम् इति वक्तव्यम् एतत् सर्वं कथं वक्तव्यम् इति तु स्वयमेव एवम् एतादृशपाठे अस्माभिः वक्तुं न शक्यते तत् इतोपि सन्निकर्षः अपेक्षते तदा एव बोधयितुं शक्यते एतावत् दूरे स्थितं चेत् एतत् बोधयितुं न शक्यते अत्र आगन्तव्यं तदा बोधयितुं शक्यते इतोपि तत्र योजनीयं लौकिकविषयतासम्बन्धेन द्रव्यप्रत्यक्षं प्रति समवायसम्बन्धेन इन्द्रियसंयोगः कारणम् इति वक्तव्यम् इति एतावत्पर्यन्तं स्थितं परन्तु इदमपि न पर्याप्तं वा न पर्याप्तं कः क्लेशो भवति द्रव्यप्रत्यक्षं प्रति इन्द्रियसंयोगः कारणम् इति सामान्यकार्यकारणभावः अयं सामान्यकार्यकारणभावः न पर्याप्तः सम्यक् नास्ति यतोहि द्रव्यप्रत्यक्षम् इति कार्यं तत्प्रति कारणं किम् इन्द्रियसंयोगः इति सामान्यतः उच्यते चेत् श्रोत्रेन्द्रियसंयोगः अत्र जायते इति कृत्वा तत्र रूपप्रत्यक्षं भवति वा
रसनेन्द्रियसंयोगः जायते जायते श्रोत्रेन्द्रियसंयोगो न भवति वस्तुगत्या रसनेन्द्रियसंयोगो भवति एवं स्वीकृत्य जिह्वायां स्थाप्यते चेत् रसनेन्द्रियसंयोगो भवति किल परन्तु रूपप्रत्यक्षं भवति वा न भवति परन्तु इन्द्रियसंयोगो जातः रूपप्रत्यक्षं न जायते द्रव्यप्रत्यक्षं न जायते तस्मात् किं कर्तव्यं सर्वत्र विशिष्यैव कार्यकारणभावो वक्तव्यः कथं वक्तव्यं तर्हि द्रव्यप्रत्यक्षं प्रति इन्द्रियसंयोगः इति न सामान्यतः द्रव्यप्रत्यक्षम् इति न तदपि वक्तव्यम् उभयत्रापि किञ्चित् सङ्कोचः कर्तव्यः चाक्षुषं प्रति चक्षुस्संयोगः कारणम् अत्र पश्यतु वस्तुतस्तु द्रव्यचाक्षुषं प्रति चक्षुस्संयोगः कारणम् एवं वक्तव्यं चाक्षुषं प्रति चाक्षुषं नाम किं चक्षुरिन्द्रियं न चाक्षुषं चक्षुरिन्द्रियजन्यप्रत्यक्षम् इत्यर्थः चाक्षुषं नाम चक्षुरिन्द्रियजन्यप्रत्यक्षं रासनं नाम रसनेन्द्रियजन्यप्रत्यक्षं घ्राणजं नाम घ्राणेन्द्रियजन्यप्रत्यक्षम् एवं लघुशब्दः चाक्षुषं रासनं घ्राणजं श्रौत्रम् एवं रूपेण तद्धितशब्दाः क्रियन्ते चाक्षुषं प्रति इत्युक्ते चक्षुरिन्द्रियं प्रति इत्यर्थो न चक्षुरिन्द्रियेण जायमानं प्रत्यक्षं प्रति किमपेक्षते चक्षुस्संयोगः अपेक्षते इत्येव विशिष्य कार्यकारणभावो वक्तव्यः एवमेव रसनेन्द्रियजन्यप्रत्यक्षं रासनं प्रति रसनेन्द्रियसंयोगः अपेक्षते तदेव उच्यते वस्तुतस्तु द्रव्यचाक्षुषं प्रति चक्षुस्संयोगः कारणं द्रव्यसमवेतचाक्षुषं प्रति चक्षुस्संयुक्तसमवायः कारणं तुल्यरीत्या इदं वेगेन पठनीयं तुल्यरीत्या सर्वत्र एकम् अवगतं चेत् तुल्यरीत्या अन्यत् सर्वम् अवगन्तुं शक्यते केवलं विशिष्य कार्यकारणभावाः उच्यन्ते पश्यन्तु द्रव्यचाक्षुषं प्रति चक्षुस्संयुक्त संयोगः कारणं द्रव्यसमवेतचाक्षुषं प्रति इत्युक्ते कोऽर्थः द्रव्ये समवायसम्बन्धेन विद्यमानं यत् रूपं तद्विषयकचाक्षुषप्रत्यक्षं प्रति किमपेक्षते चक्षुस्संयुक्तसमवायः अपेक्षते चक्षुस्संयुक्तसमवायः कारणं द्रव्यसमवेतचाक्षुषं प्रति द्रव्यसमवेतं रूपं तत्रापि समवेतं भवति रूपत्वं तद्विषयकं चाक्षुषं प्रत्यक्षम् अपेक्षते चेत् किमपेक्षते कारणं किं चक्षुस्संयुक्तसमवेतसमवायः कारणं योजयित्वा स्वयमेव कल्पयितुं शक्यते एवम् अन्यत्रापि विशिष्यैव कार्यकारणभावः वक्तव्यः अन्यत्र नाम द्रव्यविषयकरासनं प्रति द्रव्यविषयकरासनं न भवति द्रव्यसमवेतविषयकरासनं प्रति द्रव्यविषयकत्वाचं प्रति त्वगिन्द्रियेणापि द्रव्यं गृह्यते चक्षुरिन्द्रियेणापि द्रव्यं गृह्यते त्वगिन्द्रियेण एवं स्पृष्ट्वा इदं किं द्रव्यम् इति वक्तुं शक्यते खलु एवं दृष्ट्वा स्पृष्ट्वा ज्ञायते तस्मात् द्रव्यं त्वगिन्द्रियेणापि गृह्यते अतः त्वगिन्द्रियजन्यं द्रव्यप्रत्यक्षं भवति रसनेन्द्रियेण द्रव्यं न गृह्यते किन्तु रस एव गृह्यते तर्हि द्रव्यसमवेतविषयकरासनं प्रति द्रव्यसमवेतविषयकरासनं प्रति रसनेन्द्रियसंयुक्तसमवायः कारणम् एवं रीत्या सर्वत्र कार्यकारणभावो वक्तव्यः इदानीं तदुपरि एका शङ्का क्रियते परन्तु इत्यनेन परन्तु इति मुक्तावल्यां ननु इत्यर्थे बहुत्र प्रयुज्यते परन्तु इत्युक्ते ननु इति स्वीकुर्वन्तु शङ्का एका आरभ्यते पृथिवीपरमाणु नीले नीलत्वं पृथिवीपरमाणु पृथिवीत्वं च चक्षुषा कथं न गृह्यते कश्चन प्रश्नं करोति पृथिवीपरमाणुः अस्ति पृथिव्याः परमाणुः अस्ति सूक्ष्मः परमाणुः पृथिवीपरमाणु नीलरूपमस्ति नीलरूपे नीलत्वं वर्तते तत् नीलत्वं चक्षुरिन्द्रियेण द्रष्टुं शक्यते वा न शक्यते एवमेव पृथिवीपरमाणु नीले नीलत्वं पृथिवीपरमाणु पृथिवीत्वमस्ति पृथिवीपरमाणु पृथिवीत्वजातिरस्ति किल सा पृथिवीत्वजातिः चक्षुरिन्द्रियेण द्रष्टुं शक्यते वा न द्रष्टुं शक्यते तत् पृच्छति चक्षुषा कथं न गृह्यते इति पृच्छति वदन्तु उत्तरं वदन्तु किमर्थं न गृह्यते चक्षुरिन्द्रियेण उद्भूतरूपं नास्ति परमाणुरेव न गृह्यते तर्हि परमाणु विद्यमानं पृथिवीत्वं कथं गृह्यते तत्र
उद्भूतरूपं नास्ति इति एतैः समाधानम् उक्तम्। उद्भूतरूपं नास्ति, महत्त्वं नास्ति। उद्भूतरूपं नास्ति वा? उद्भूतरूपम् अस्ति। पश्यन्तु, अन्यथापि परमाणुरूपे, परमाणु पृथिवी परमाणु विद्यमाने रूपे विद्यमाने रूपत्वे उद्भूतरूपं भवति वा? एवमेव परमाणु विद्यमाने पृथिवीत्वे उद्भूतरूपं भवति वा? परमाणु भवति तावदेव खलु। तर्हि परमाणु विद्यमानम् उद्भूतरूपम् इत्युक्ते परमाणु उद्भूतरूपं महत्त्वं च अस्ति चेत् परमाणु विद्यमानं पृथिवीत्वं गृह्यते। एवमेव नियमः। परमाणु उद्भूतरूपम् अस्ति चेत् परमाणु विद्यमानं पृथिवीत्वं गृह्यते, परमाणु रूपे विद्यमानं रूपत्वं गृह्यते, एवं वक्तव्यं। तर्हि परमाणु पृथिवी परमाणु विद्यमाने नीलरूपे विद्यमानं यत् नीलत्वं तस्य ग्रहणं किमर्थं न भवति इति पृष्टे अतीन्द्रियत्वमेव कुतः इति प्रश्नः भोः। अतीन्द्रियत्वमेव कुतः? इन्द्रियेण किमर्थं न गृह्यते? नीलरूपे विद्यमानं नीलत्वम् अतीन्द्रियं वा? तथा न। नीलरूपम् अत्र अस्ति, नीलत्वं मया गृह्यते। नीलरूपम् अत्र कर्टन् मध्ये अस्ति, तत् नीलत्वं मया गृह्यते खलु। नीलत्वम् अतीन्द्रियं वा? नास्ति। परन्तु कः क्लेशः? परमाणु विद्यमाने नीलरूपे विद्यमानं नीलत्वं चक्षुरिन्द्रियेण न गृह्यते। किमर्थं न गृह्यते? तत्र उच्यते तैः उक्तरीत्या परम्परासम्बन्धेन महत्त्वम् उद्भूतरूपवत्वं च अपेक्षते। परम्परासम्बन्धेन महत्त्वम् उद्भूतरूपवत्वं च अपेक्षते इति। तद्भवति वा इत्युक्ते भवति वा? न भवति। यतः परम्परासम्बन्धः कः? स्वाश्रयसमवेतसमवेतत्वं। परमाणु नीले विद्यमानं नीलत्वं बुद्धौ स्थापयन्तु। नीलत्वं नीलत्वे परम्परासम्बन्धेन उद्भूतरूपवत्वम् अपेक्षते। उद्भूतरूपं परमाणु अस्ति, महत्त्वं परमाणु अस्ति। एकं स्वीकुर्मः, महत्त्वं स्वीकुर्मः। महत्त्वं परमाणु अस्ति। स्वाश्रय समवेत समवेतत्वसम्बन्धेन परमाणु विद्यमानं महत्त्वं नीलत्वे अस्ति। अस्ति खलु? अतएव उच्यते परमाणु महत्त्वं नास्ति। यदि स्यात् तर्हि उपलभ्येत। महत्त्वं नास्ति इति कृत्वा एव न उपलभ्यते इति वक्तव्यं। परमाणु विद्यमानं महत्त्वं स्वपदेन गृह्यते इति वक्तुं न शक्यते। परमाणु महत्त्वमेव नास्ति। परम्परासम्बन्धेन महत्त्वं तत्र अपेक्षते, नीलत्वे अपेक्षते। परम्परासम्बन्धेन महत्त्वं नीलत्वे अपेक्षते। परम्परासम्बन्धः कः? स्वाश्रय समवेत समवेतत्वं। स्वं महत्त्वं, स्वाश्रयः द्रव्यं, तत् समवेतं नीलरूपं, तत्र समवायसम्बन्धेन नीलत्वमस्ति। स्वाश्रय समवेत समवेतत्वसम्बन्धेन नीलत्वे महत्त्वम् अपेक्षते, तर्हि गृह्यते इति वक्तव्यं। परमाणु महत्त्वमेव नास्ति, तस्मात् स्वाश्रयः इत्यनेन परमाणु स्वं महत्त्वं गृहीतं चेत् स्वाश्रयः इत्यनेन परमाणुः गृहीतुं न शक्यते। तस्मात् स्वाश्रय समवेत समवेतत्वसम्बन्धेन नीलत्वे, तस्मिन् नीलत्वे महत्त्वं नास्ति, अत एव न गृह्यते इति उक्तं खलु एतैः। तथा वक्तव्यम् इति समाधानं स्यात्, परन्तु तथा न। खण्डयति। पश्यन्तु पृथिवी परमाणु नीले नीलत्वं, पृथिवी परमाणु पृथिवीत्वं च चक्षुषा कथं न गृह्यते? तत्र परस्परम्परया उद्भूतरूपस्पर्शसम्बन्धस्य महत्त्वसम्बन्धस्य च सत्वात् इति। पश्यन्तु, परम्परया अस्त्येव। भवता परमाणुं स्वीकृत्यैव अयं परम्परासम्बन्धः वक्तव्यः इति अस्ति वा? तथा नास्ति। घटः स्वीक्रियतां, घटे महत्त्वमस्ति। पश्यन्तु कथं प्रश्नः क्रियते। घटे महत्त्वमस्ति, महत्त्वस्य स्वाश्रयः, महत्त्वं स्वं, स्वाश्रयः घटः, तत्र नीलरूपमस्ति, नीलरूपे नीलत्वमस्ति। तर्हि स्वं महत्त्वं, स्वाश्रयः घटः, तत्र नीलरूपं, तत्र नीलत्वं। स्वाश्रय समवेत समवेतत्वसम्बन्धेन घटे घटान्तर्भावेन, शास्त्रभाषा तथैव, घटान्तर्भावेन स्वाश्रय समवेत समवेतत्वसम्बन्धेन महत्त्वसम्बन्धः नीलत्वे अस्ति।
तदेव नीलत्वम् अत्रापि अस्ति। नीलत्वं जातिः खलु, अत एव नीलत्वपर्यन्तम् आनीतं। नीलत्वं जातिः एकमेव। इदं नीलत्वं तदेव नीलत्वं परमाणुनीलरूपेऽप्यस्ति। तर्हि नीलत्वम् एकमेव इति कृत्वा नीलत्वे अनेन परम्परासम्बन्धेन महत्त्वं नास्ति इति वक्तुं न शक्यते। महत्त्वं कुत्रचित् अस्ति। परमाणु नास्ति चेत् मास्तु, नीलत्वे अस्ति वा? अस्ति। एवमेव पृथिवीत्वं, परमाणु पृथिवीत्वम् अस्ति। पृथिवीत्वं घटेऽप्यस्ति। घटे विद्यमानं तदेव पृथिवीत्वं परमाणुः अस्ति किल। परमाणु महत्त्वं मास्तु, घटे महत्त्वम् अस्ति। तर्हि घटे विद्यमानं महत्त्वं गृह्णीमश्चेत् स्वं घटमहत्त्वं, स्वाश्रयः घटः, तत्र समवायसम्बन्धेन पृथिवीत्वम् अस्ति। तर्हि स्वाश्रयसमवेदत्वसम्बन्धेन पृथिवीत्वे महत्त्वम् अस्ति, महत्त्वसामानाधिकरण्यमस्ति। महत्त्वसामानाधिकरण्यं स्वाश्रयसमवेदसमवेदत्वसम्बन्धेन अस्ति। तर्हि तदेव पृथिवीत्वं परमाणुवप्यस्ति, पृथिवीपरमाणुवप्यस्ति इति कृत्वा किमर्थं तस्य प्रत्यक्षं न स्यात् इति प्रश्नस्य आशयः। पङ्क्तिः पठित्वा समयः न मया याप्यते, समाधानम् उच्यते। अग्रिमपुटे तस्मात् इत्यनेन समाधानम् उक्तं। तस्मात् किं कर्तव्यं? किमपि न कर्तव्यं, युष्माभिः सन्निकर्षः परिष्कर्तव्यः। सन्निकर्षः कः इति उक्तं, यः सन्निकर्षः भवता उक्तः तत्र किञ्चित् योजनीयं। पश्यन्तु, रूपत्वं गृहीतव्यं, रूपत्वं त्यज्यतां, तत् किञ्चित् कठिनं। पृथिवीत्वं गृहीतव्यं। पृथिवीत्वस्य ग्रहणे कः सन्निकर्षः अपेक्षते? संयुक्तसमवायः इति उक्तं। संयुक्तसमवायसम्बन्धेन पृथिवीत्वं गृह्यते इति उक्तं। तत्र संयुक्तसमवायसम्बन्धेन परमाणु अपि पृथिवीत्वं किमर्थं न गृह्यते इति प्रश्नः कृतः। महत्त्वाभावात् इति भवता समाधानम् उक्तं। भोः, महत्त्वं कुत्रापि पृथिवीत्वे साक्षात् सम्बन्धेन न भवति, उच्यते चेत् परम्परासम्बन्धेनैव वक्तव्यं। परम्परासम्बन्धेन घटान्तर्भावेन वक्तुं शक्यते इति प्रश्नः कृतः। घटान्तर्भावेन महत्त्वसामानाधिकरण्यं पृथिवीत्वे अस्ति, तदेव पृथिवीत्वं परमाणुः अपि अस्ति। तर्हि किमर्थं न गृह्यते इति प्रश्नः जातः। अतः सत्यम् अस्त्येव। तर्हि किं कर्तव्यं? सन्निकर्षः परिष्कर्तव्यः। कथम् इत्युक्ते महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः इति वक्तव्यं। महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः। पृथिवीत्वस्य ग्रहणे कः सन्निकर्षः चक्षुषः इति पृष्टे चक्षुस्संयुक्तसमवायः इति एतावत्पर्यन्तम् उक्तं। न पर्याप्तं, महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः इति वक्तव्यं। तथा सति महत्त्वं यत्र अस्ति, महत्त्वं यत्र अस्ति तत्रैव पृथिवीत्वं चक्षुषा गृह्यते इति निरूपयितुं शक्यते। तर्हि परमाणौ पृथिवीत्वं किमर्थं न गृह्यते इति पृष्टे परमाणौ महत्त्वं नास्ति, घटे महत्त्वमस्तु। तेन किं? परमाणौ महत्त्वं विना परमाणौ विद्यमानं पृथिवीत्वं नैव गृह्यते। यतोहि महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः नास्ति इति समाधानं। परमाणौ महत्त्वं नास्ति किल, तर्हि परमाणौ चक्षुस्संयुक्तसमवायस्तु भवति। चक्षुस्संयुक्तः परमाणुः, तत्समवायः पृथिवीत्वे, सम्यगेव। तत्र महत्त्वावच्छिन्ने चक्षुस्संयुक्तसमवायः, महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः। महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः इत्यस्य कोऽर्थः? महत्त्वावच्छिन्ने, महत्त्वविशिष्टे, न तु महत्त्व उपलक्षिते। महत्त्वविशिष्टे चक्षुस्संयुक्तसमवायः कारणम् इति निष्कर्षः कर्तव्यः। तर्हि महत्त्ववैशिष्ट्यं परमाणुः अस्ति वा? नास्ति। तर्हि महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः सः न भवति। चक्षुस्संयुक्तसमवायस्तु भवति, परन्तु महत्त्वविशिष्टचक्षुस्संयुक्तसमवायो न भवति, परमाणुः महत्त्वाभावात्। अतः महत्त्वं सामानाधिकरण्यं घटे घटान्तर्भावेन अस्ति कृत्वा प्रयोजनं नास्ति। सत्यं, महत्त्ववैशिष्ट्यं पृथिवी न एवं कृतं। सत्यं, भवतां प्रश्नः कः? महत्त्ववैशिष्ट्यं पृथिवीत्वे खलु वक्तव्यम् इति। महत्त्ववैशिष्ट्यं पृथिवीत्वे उक्त्वा प्रश्नः कृतः। खण्डनदशायां महत्त्ववैशिष्ट्यं पृथिवीत्वे न स्थाप्यते, सन्निकर्षघटकतया स्थाप्यते। पृथिवीत्वस्य ग्रहणाय यः सन्निकर्षः भवता उक्तः सः केवलं चक्षुस्संयुक्तसमवायरूपो न, किन्तु महत्त्वावच्छिन्ने चक्षुस्संयुक्तसमवायः इति वक्तव्यम्। एवञ्च सन्निकर्षे विशेषणं दत्तं।
पृथिवीत्वे तु इदानीमपि महत्त्वसन्निग्रहसामानाधिकरण्यम् अस्ति, नास्ति इति न, परन्तु पृथिवीत्वस्य ग्रहणाय यः सन्निकृषः भवता कल्पनीयः सः सन्निकृषः कीदृशो भवेत्? महत्त्ववति चक्षुसंयुक्तसमवायः भवेत्। किं न महत्त्ववति इत्युक्ते कोऽर्थः? महत्त्ववति चक्षुसंयोगः, चक्षुसंयोगे स्थापनं क्रियते। एवं संयोगे सन्निकर्षघटकतया कश्चन संयोगः अस्ति खलु, तस्य संयोगस्य विशेषणं दीयते। निष्कर्षं कृत्वा वक्तव्यं चेत् एवं महत्त्वावच्छिन्ने यः चक्षुस्संयोगः तत्संयुक्तसमवायः इत्यर्थः। महत्त्वावच्छिन्नचक्षुस्संयुक्तसमवायः, महत्त्वावच्छिन्नत्वं संयुक्ते विशेषणं। समीचीनं? महत्त्वावच्छिन्नत्वं चक्षुसंयुक्तः महत्त्वावच्छिन्नो भवेत् इत्यर्थः। चक्षुसंयुक्तः यः पदार्थः सः महत्त्वावच्छिन्नो भवेत्, तदा एव महत्त्वावच्छिन्ने चक्षुसंयुक्ते समवायः सन्निकर्षः। एवञ्च महत्त्वावच्छिन्नत्वं कुत्र विशेषणं? चक्षुसंयुक्ते विशेषणम्। एवं विशेषणं दत्वा सन्निकर्षः परिष्कर्तव्यः इत्याशयेन खण्डनं करोति। तस्मात् उद्भूतरूपावच्छिन्नमहत्त्वावच्छिन्नचक्षुसंयुक्तसमवायस्य द्रव्यसमवेतचाक्षुषप्रत्यक्षे तादृशचक्षुसंयुक्तसमवेतसमवायस्य द्रव्यसमवेतसमवेतचाक्षुषे कारणत्वं वाच्यं वक्तव्यम् इति समाधानम्। एवमेव रूपस्यापि उद्भूतरूपं कारणमित्यत्रापि उद्भूतरूपावच्छिन्नचक्षुसंयुक्तसमवायः, उद्भूतरूपावच्छिन्नचक्षुसंयुक्तसमवेतसमवायः सर्वत्र एवं रीत्या वक्तव्यम् इति समाधानम् उक्तम्। इत्थम् एवमेव इतोपि सन्निकर्षस्य परिष्कारः कर्तव्यः। इत्थञ्च परमाणुनीलादौ न नीलत्वादिग्रहः। कुतः? परमाणौ चक्षुसंयोगस्य महत्त्वावच्छिन्नत्वाभावात्। पश्यतु, परमाणु यश्चक्षुसंयोगः सः महत्त्वावच्छिन्नो नास्ति, तस्मात् संयुक्ते विशेषणम् अथवा संयोगे वा विशेषणं, संयोगे वा सामानाधिकरण्येन विशेषणं महत्त्वम् एवं कर्तुं शक्यते। परमाणु चक्षुसंयोगस्य महत्त्वावच्छिन्नत्वाभावात् एवमित्यग्रे अन्यः विषयः। एवं वायुवादौ न सत्तादिचाक्षुषं तत्र चक्षुसंयोगस्य रूपावच्छिन्नत्वाभावात्। वायौ सत्ताजातिरस्ति खलु, सत्ताजातिः कुत्र कुत्र अस्ति? द्रव्ये गुणे कर्मणि। वायुद्रव्यं, वायौ सत्ताजातिरस्ति, परन्तु वायौ सत्ताजातिः चक्षुषा ग्रहीतुं न शक्यते। किमर्थं? वायुः चक्षुषा ग्रहीतुं न शक्यते, तदेव कारणम्। इयमेव सत्ताजातिः घटेप्यस्ति इति कृत्वा वायौ सह चक्षुषा गृह्यते वा? वायौ न गृह्यते। उक्तेन कारणेन तत्र वारणीयं। तत्र चक्षुसंयोगस्य रूपावच्छिन्नत्वाभावात्। अयम् अन्यो विषयः इति न, स एव विषयः। एवं यत्र घटस्य इतः परं वक्ष्यमाणः विषयः अन्यः। यत्र घटस्य मध्यावच्छेदेन आलोकसंयोगः, चक्षुसंयोगस्तु बाह्यावच्छेदेन, तत्र घटप्रत्यक्षाभावात् आलोकसंयोगावच्छिन्नत्वं चक्षुसंयोगे विशेषणं देयम्। पश्यन्तु, चक्षुसंयोगः अस्ति इति कृत्वा सर्वं प्रत्यक्षं भवति वा? न भवति। अत्र सर्वत्र अन्धकारः, इदानीमपि चक्षुसंयोगः अस्ति, नास्ति वा? अंधकारः अस्ति इति कृत्वा चक्षुसंयोगो नास्ति इति न, यतोहि चक्षुः तेजोरूपं द्रव्यं, तत् इदम् उद्घाटितं चेत् बहिर्गच्छत्येव, तस्य स्वभावः सः। चक्षुरिन्द्रियं बहिर्गमनशीलम्, उपनिषदि अपि उच्यते पराञ्चि खानि इति। इन्द्रियाणि बहिर्गमनस्वभावानि भवन्ति। अंधकारः अस्ति इति कृत्वा चक्षुरिन्द्रियं बहिर्गच्छति इति न गच्छति इति न, अवश्यं गच्छति। तर्हि अंधकारेपि चक्षुरिन्द्रियस्य घटेन सह संयोगो भवति, तर्हि किमर्थं न गृह्यते? तस्मात् किं कर्तव्यम्? आलोकसंयोगः अपेक्षते। स च आलोकसंयोगः घटे अपेक्षते इत्येतावन्मात्रं न। सामान्यतः अस्माभिः किमुच्यते? यः घटः अस्माभिः गृहीतव्यः तस्मिन् घटे आलोकसंयोगोऽप्यपेक्षते इति उच्यते। अंधकारे सर्वत्र अंधकारः खलु, तर्हि घटे आलोकसंयोगो नास्ति, अत एव चक्षुरिन्द्रियसंयोगः अस्ति चेदपि घटो न गृह्यते इति अस्माभिः समाधानम् उच्यते। तदुपरि कश्चन पृच्छति, भोः इदं न पर्याप्तं, यतोहि घटः अस्ति, घटस्य अस्मिन् पार्श्वे टार्च् स्थाप्यते, टार्च् लैट् आगतम्, अस्मिन् पार्श्वे
आलोकसंयोगः अस्ति, चक्षुसंयोगस्तु अस्मिन् पार्श्वे अस्ति, आलोकसंयोगः अस्मिन् पार्श्वे, चक्षुसंयोगः अस्मिन् पार्श्वे, तर्हि प्रत्यक्षीकर्तुं शक्यते वा? न शक्यते। भवता किमुक्तम्? आलोकसंयोगः अपेक्षते इत्युक्तम्। आलोकसंयोगः अस्ति इदानीं तस्मिन्नेव घटे अन्यस्मिन् पार्श्वे आलोकसंयोगः अस्ति, किमर्थं न प्रत्यक्षीक्रियते? तर्हि किं कर्तव्यं? सन्निकर्षे विशेषणं देयम्। इदमपि यदवच्छेदने यस्मिन् प्रदेशे सन्निकर्षः तस्मिन् प्रदेशे आलोकसंयोगः अपेक्षते इत्यस्य कोऽर्थः? आलोकसंयोगावच्छिन्नप्रदेशे चक्षुसंयोगः अपेक्षते इति वक्तव्यम् इति। तदेव उच्यते। एवं यत्र घटस्य मध्यावच्छेदेन आलोकसंयोगः, चक्षुसंयोगस्तु बाह्यावच्छेदेन, तत्र घटप्रत्यक्षाभावात् घटप्रत्यक्षं न भवति इति कृत्वा आलोकसंयोगावच्छिन्नत्वं चक्षुसंयोगे विशेषणं देयम्। आलोकसंयोगावच्छिन्नचक्षुसंयोगः कारणम् इति वक्तव्यम्। एवञ्च किं जातं? महत्वावच्छिन्न, उद्भूतरूपावच्छिन्न, आलोकसंयोगावच्छिन्न चक्षुसंयोगः सन्निकर्षः, सर्वं सन्निकर्षस्यैव विशेषणत्वेन योजयित्वा परिष्कृत्य स्थापितमस्ति इति अवगन्तव्यम्। एवं द्रव्यस्पार्शनप्रत्यक्षे त्वक्संयोगः कारणम्। इतः परं वेगेन पठामः, समानरीत्या अस्ति। एवं द्रव्यस्पार्शनप्रत्यक्षे त्वक्संयोगः, त्वगिन्द्रियसंयोगः कारणं। द्रव्यसमवेतस्पार्शनप्रत्यक्षे त्वक्संयुक्तसमवायः कारणं। द्रव्यसमवेतस्पार्शनप्रत्यक्षे त्वक्संयुक्तसमवेतसमवायः कारणम्। उपरि उपरि गच्छति। अत्रापि महत्वावच्छिन्नत्वम् उद्भूतस्पर्शावच्छिन्नत्वं च पूर्ववदेव बोध्यं। पूर्ववदेव सर्वं किं निवेश्य निष्कर्ष कृत्वा स्थापनीयम्। एवं गन्धप्रत्यक्षे घ्राणसंयुक्तसमवायः, गन्धसमवेतस्य घ्राणजन्यप्रत्यक्षे घ्राणसंयुक्तसमवेतसमवायः कारणम्। एवं रसप्रत्यक्षे रसनासंयुक्तसमवायः, रससमवेतरासनप्रत्यक्षे रससमवेतरासनप्रत्यक्षं नाम रसे समवेतं रसत्वं तद्विषयकं रासनप्रत्यक्षं भवति। येन इन्द्रियेण यद् गृह्यते तन्निष्ठा जातिरपि गृह्यते इति कृत्वा रसः रसनेन्द्रियेण गृह्यते, तर्हि रसत्वं तदपि रसनेन्द्रियेण गृह्यते इति रीत्या रससमवेतरासनप्रत्यक्षे रससमवेतविषयकरासनप्रत्यक्षे रसनासंयुक्तसमवेतसमवायः कारणम्। शब्दप्रत्यक्षे श्रोत्रावच्छिन्नसमवायः कारणम्। शब्दप्रत्यक्षे श्रोत्रावच्छिन्नसमवायः कारणं। कः अर्थः? श्रोत्रं नाम आकाशः, कर्णषष्कुल्यवच्छिन्नम् आकाशः श्रोत्रं। श्रोत्रावच्छेदेन शब्दः अपेक्षते। शब्दः यत्र कुत्रापि उत्पन्नः इति कृत्वा न श्रोतुं शक्यते। तत्र इन्द्रियाणाम् अयं स्वभावः। किं? प्राप्यकारित्वम्। इदं श्रुतं वा? इन्द्रियाणि प्राप्यकारीणि, अयं शब्दः न श्रुतः। तत्र बौद्धैः सह विवादः अस्ति। बौद्धाः केषाञ्चित् इन्द्रियाणां प्राप्यकारित्वं नास्ति इति वदन्ति। प्राप्यकारित्वं नाम विषयं प्रति सम्बन्धं प्राप्यैव इन्द्रियं विषयं गृह्णाति इत्यर्थः। केचन तत्र भ्रमं प्राप्नुवन्ति। प्राप्यकारित्वं नाम इन्द्रियं विषयदेशं गत्वा विषयं स्वीकरोति इति, तथा नास्ति। यदि वा इन्द्रियं विषयदेशं गच्छेत् अथवा विषयः अत्र आगच्छेत्, यदि वा इन्द्रियं विषयदेशं प्रति गच्छेत्, यथा इदानीं चक्षुरिन्द्रियं विषयं प्रति गच्छति, श्रोत्रेन्द्रियं विषयं प्रति गच्छति वा? श्रोत्रेन्द्रियं विषयं प्रति गच्छति वा? पश्यतु, अस्माकं प्रकोष्ठात् बहिः कश्चन शब्दः आगतः, उत्पन्नः, भेरीताडनं जातम् अथवा घण्टानादः उत्पन्नः। घण्टानादः कुत्र उत्पन्नः? तत्र श्रोत्रेन्द्रियं गच्छति वा? किमर्थं न गच्छति? किमर्थं न गच्छति? किमर्थं न गच्छति वदतु? श्रोत्रेन्द्रियं बहिः कुतः न गच्छति? श्रोत्रेन्द्रियं नाम किम्? आकाशः। आकाशस्तु विभुपदार्थः, तस्य गमनमेव नास्ति। भोः, आकाशः तत्रापि अस्ति, किमर्थं गन्तव्यम् इति न प्रष्टव्यं। कः आकाशः? श्रोत्रेन्द्रियं। तत्रत्य आकाशः श्रोत्रेन्द्रियं वा? कर्णषष्कुल्यवच्छिन्नम् आकाशः श्रोत्रेन्द्रियं। कर्णषष्कुल्यवच्छिन्नम् अवच्छिन्नः आकाशः तत्र गच्छति वा? न गच्छति।
नैव गच्छति। तस्मात् कः उपायः? शब्दः अत्र आगच्छेत्। शब्दः अत्र आगच्छति वा? तत्र उत्पन्नः शब्दः अत्र आगच्छति वा? आगच्छति वा? कथम् आगच्छति इत्यस्य कोऽर्थः? तत्र उत्पन्नः शब्दः आगच्छति इत्युक्ते आगमनम् इति एका क्रिया खलु। क्रिया गुणे भवति वा? क्रिया गुणे भवति वा? शब्दस्तु गुणः, तर्हि शब्दस्तु न आगच्छति। आकाशोऽपि न गच्छति भोः, शब्दोऽपि न गच्छति। आकाशः विभुद्रव्यम् इति कृत्वा न गच्छति। अस्तु, न न न इन्द्रियं नाम सर्वोऽपि आकाशः इन्द्रियं न। कर्णषष्कुल्यवच्छिन्नः आकाशः इन्द्रियं। कर्णषष्कुल्यवच्छिन्ने आकाशे शब्दः आगच्छेत्, तदानीमेव श्रोतुं शक्यते। तदर्थं यदि वा युष्माभिः हेड्सेट् स्थापनीयं तर्हि अत्रैव आगत्य शब्दस्य उत्पत्तिर्भवति। कर्णषष्कुल्यवच्छिन्ने नभसि उत्पत्तिः भवति। तत्र उत्पन्नश्चेत् सः शब्दः अत्र न आगच्छति। तस्मात् किं कर्तव्यं? सः शब्दः आगच्छति इति न वदन्तु, सः शब्दः अन्यं शब्दं जनयति। सः शब्दः अन्यं शब्दं जनयति। सोऽप्यन्यं सोऽप्यन्यं सोऽप्यन्यम् इत्येवं रीत्या अन्यः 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 अनेके शब्दाः उत्पन्नाः। अन्तिमः कश्चन शब्दः अत्र उत्पन्नः, सः शब्दः अस्माभिः श्रूयते, संयुक्त संयोग समवायसम्बन्धेन श्रूयते। वीचीतरङ्गन्यायेन उत्पद्यते इति उच्यते खलु। वीचीतरङ्गन्यायेन वीची एकं तरङ्गं जनयति, सः तरङ्गः पुनः तरङ्गान्तरं पुनस्तरङ्गान्तरम् इत्येवं रीत्या यथा तत्र जले पाषाणप्रक्षेपे कृते एवं तरङ्गः जायते, सः पुनः तरङ्गः पुनः तरङ्गः पुनः तरङ्गः अन्तिमतरङ्गः अस्माकं सकाशे आगच्छति। तद्वत् शब्दस्य तदेव उच्यते शब्दप्रत्यक्षे श्रोत्रावच्छिन्नसमवायः कारणम् इत्युक्तम्। प्रतिध्वनिस्थले अन्या रीतिः। प्रतिध्वनिस्तु शब्दान्तरं। प्रतिध्वनिर्नाम अन्यः शब्दः तत्र उत्पद्यते इत्येव। मया कश्चन शब्दः श्रुतः, मया यः शब्दः उत्पादितः तद्वदेव अन्यः कश्चन शब्दः अन्यस्मात् श्रूयते। अयं खलु प्रतिध्वनिः। अत्र किं भवति? यस्मिन् स्थले सः शब्दः उत्पद्यते तत्र आकाशः वर्तते, शब्दस्य समवायिकारणं तत्र अस्ति। तस्मिन् आकाशे सः शब्दः उत्पद्यते, तस्य उत्पद्यमानस्य शब्दस्य समवायिकारणं तत्र अस्ति। वायुसंयोगः निमित्तकारणं तदपि तत्र अस्ति। असमवायिकारणं, क्षम्यतां, वायुसंयोगः असमवायिकारणं तदपि तत्र अस्ति। निमित्तकारणं किम् इत्युक्ते मदीयशब्दः निमित्तकारणं, मया उत्पादितशब्दः निमित्तकारणम्। एवञ्च इतः इदं मया उत्पादितशब्दः निमित्तकारणमिति कृत्वा एतन्निमित्तकत्वात् सोऽपि शब्दः एतत् सदृशः श्रूयते इति प्रतिध्वनिस्थले प्रक्रिया एवं वर्तते। सः शब्दः पुनः तत्र उत्पन्नशब्दः पुनः आगच्छति, ततः आगच्छति नाम ततः अन्यः शब्दः ततः अन्यः शब्दः इत्येवं क्रमेण मम श्रोत्रेन्द्रियं प्रति आगच्छति। आगच्छति नाम अत्र तत् सदृशः शब्दः पुनः उत्पद्यते, सः मया श्रूयते। एवञ्च इदं ज्ञातव्यं, कदापि उत्पन्नः शब्दः अन्यत्र उत्पन्नः शब्दः मया नैव श्रूयते। अन्यत्र उत्पन्नः भैरीशब्दो वा मणिनादो वा मृदङ्गनादो वा अन्यत्र उत्पन्नः मया न श्रूयते। तत् सदृशः अनेक शब्दाः सदृशाः अनेके उत्पन्नाः, अन्तिमः शब्दः अत्र उत्पन्नः सः श्रूयते। सादृश्यात् भ्रान्तिः, स एव शब्दः मया श्रुतः इति एवं प्रक्रिया नैयायिकानां। शब्दप्रत्यक्षे श्रोत्रावच्छिन्नसमवायः कारणं तद्विषये किञ्चित् उक्तम्। इतः परं शब्दसमवेतश्रावणप्रत्यक्षे श्रोत्रावच्छिन्नसमवेतसमवायः कारणम्। अत्र सर्वं प्रत्यक्षं लौकिकं बोध्यम्। इदानीं यद्यदुच्यते प्रत्यक्षविषये तत्सर्वं लौकिकप्रत्यक्षविषये उच्यते, अलौकिकप्रत्यक्षविषये तु वक्ष्यते। वक्ष्यमाणम् अलौकिकप्रत्यक्षम् इन्द्रियसंयोगादिकं विना अपि भवति ज्ञायते। इन्द्रियसंयोगं साक्षात् इन्द्रियसंयोगो नास्ति, तथापि अलौकिकप्रत्यक्षं भवति। तत् किमिति अनन्तरं वदिष्यामि। एवम् आत्मनः प्रत्यक्षे आत्मा प्रत्यक्षो वा? आत्मा प्रत्यक्षो वा? न। उद्भूतरूपं नास्ति इति कृत्वा प्रत्यक्षं न भवति वा? ओहो, उद्भूतरूपं नास्ति इति कृत्वा चक्षुरिन्द्रियेण द्रष्टुं न शक्यते इत्येव।
आत्मा प्रत्यक्षः आत्मा प्रत्यक्षीकर्तुं शक्यते तर्हि तद्विषये आत्मा अस्ति न वा इति किमर्थं कोलाहलः इत्युक्ते शरीरापेक्षया अन्यत्वेन प्रत्यक्षीकर्तुं न शक्यते आत्मा प्रत्यक्षीकर्तुं शक्यते अहम् इति ज्ञानमस्ति खलु तस्मिन् ज्ञाने आत्मा विषयः मनोग्राह्यं मनोरूपेण इन्द्रियेण आत्मा प्रत्यक्षीक्रियते यतोहि मनः संयोगः अस्ति आत्मना सह आत्मा अनुभूतः अनुभूयते अहम् इति अनुभूयते खलु अहम् इति ज्ञानं कस्यचित् नास्ति वा सर्वस्यापि अस्ति सर्वस्यापि अहम् इति प्रत्यक्षज्ञानमस्ति अस्ति किल तर्हि आत्मा प्रत्यक्षीक्रियते इति वक्तव्यं चक्षुषा दृश्यते इति मया उक्तं मनसा दृश्यते तत्र आत्मा आत्मनः ग्रहणे मनस्संयोगः कारणं तदेव उक्तम् आत्मनः प्रत्यक्षे मनस्संयोगः कारणम् आत्मसमवेतमानसप्रत्यक्षे मनस्संयुक्तसमवायः कारणम् आत्मसमवेतं किं सुखं ज्ञानं सुखम् इच्छा इत्यादिकम् आत्मनि समवायसम्बन्धेन विद्यमानाः गुणाः तत् प्रत्यक्षीक्रियते खलु अहं सुखी इति प्रत्यक्षज्ञानम् अहं सुखी न वा इति अन्यस्य सकाशे पृष्ट्वा ज्ञायते वा नास्ति खलु स्वयमेव ज्ञायते यदा सुखम् उत्पद्यते अहं सुखी इति प्रत्यक्षं भवति यदा दुःखम् उत्पद्यते झटित्येव ज्ञायते खलु तर्हि तत्सर्वं प्रत्यक्षं तत्र किं कारणं मनस्संयुक्तसमवायः सन्निकर्षः कारणं मनस्संयुक्तसमवायः आत्मसमवेतमानसप्रत्यक्षे सुखत्वादिकं तस्य मानसप्रत्यक्षे मनस्संयुक्तसमवेतसमवायः कारणम् इतः परम् अभावप्रत्यक्षे किं कारणम् इति इतः परं विचारः सः विचारः मम विषयो न ह्यः जातम् अभावप्रत्यक्षं मया न वक्तव्यं तस्मात् तद् वक्तव्यं नाम वक्तुं शक्यते कोऽपि क्लेशो नास्ति युष्माभिरेव वक्तुं शक्यते तत्र यः संयोगो वा संयुक्तसमवायो वा इति किञ्चित् उक्तं खलु तस्य उपरि विशेषणता इति योजनीयं तावदेव अत्र किञ्चित् पश्यामः किमर्थं त्यजामः पश्यामः अभावप्रत्यक्षे समवायप्रत्यक्षे च इन्द्रियसम्बद्धविशेषणता हेतुः अभावप्रत्यक्षे समवायप्रत्यक्षे अभावप्रत्यक्षस्य उदाहरणं वदतु भूतले घटो नास्ति भूतलं घटाभाववत् इति प्रत्यक्षं जायते तर्हि अभावस्य इदं प्रत्यक्षम् अभावेन सह कः सन्निकर्षः चक्षुस्संयुक्तविशेषणता इत्युच्यते चक्षुस्संयोगः भूतलेन सह अस्ति तत्र घटाभाववत् भूतलम् इति ज्ञानं भवति घटाभाववत् भूतलम् इत्यत्र भूतले विशेषणतया घटाभावः ज्ञाने विषयीक्रियते तर्हि तस्य कारणीभूतः कश्चन सन्निकर्षः स्वरूपसम्बन्धविशेषः कश्चन उच्यते चक्षुस्संयुक्तविशेषणता इति चक्षुस्संयुक्तविशेषणता नाम ज्ञानीयविशेषणता इत्यर्थो न सः कश्चन स्वरूपसम्बन्धविशेषः इति वक्तव्यं तत्सर्वं ह्यः एव उक्तं एवं प्रश्नः योजनीयः आत्मनः प्रत्यक्षं सर्वदा सुखदुःखादि यत्किञ्चित् विशेषगुणं विना न भवति अयं कश्चन नियमः आत्मनः प्रत्यक्षं प्रति आत्मनः प्रत्यक्षम् इत्युक्ते अहं केवलम् अहम् इति न भवति अहं सुखी इति वा अहं दुःखी इति वा अहं ज्ञानवान् अहं द्वेषवान् अहम् इच्छावान् किञ्चित् तत्र आत्मविशेषगुणस्य प्रतीतिरपेक्षते आत्मविशेषगुणं विहाय केवलम् आत्मनः प्रत्यक्षं नाङ्गीक्रियते इत्यस्ति अत एव सुषुप्तौ आत्मनः प्रत्यक्षं नास्ति किमर्थं नास्ति इत्युक्ते सुषुप्तौ यदि सुखं वा दुःखं वा ज्ञानं वा इच्छा वा द्वेषो वा कृतिर्वा कश्चन आत्मगुणः भासते चेत् तेन गुणेन सह आत्मनोपि प्रत्यक्षं संभवति इति वक्तुं शक्यते परन्तु कश्चिदपि विशेषगुणः सुषुप्तौ न जायते इति कृत्वा सुषुप्तौ आत्मनः प्रतीतिर्न भवति इति उच्यते इदानीं सः महोदयः पृच्छति महान्तः ज्ञानिनः केवलम् आत्मस्वरूपं साक्षात्कुर्वन्ति इति शास्त्रे व्यवहारः अस्ति तत् कथम् इति प्रश्नः यतोहि तत्र सुखं
दुःखम् इत्यादिकं नास्ति किल तर्हि केवलम् आत्मस्वरूपं कथं ते साक्षात्कुर्युः इति पृष्टे तत् वेदान्तशास्त्ररीत्या चेत् अन्या रीतिः तत्र अयं नियमः नापेक्षते इति केवलम् आत्मस्वरूपं ग्रहीतुम् एवं नियमः इति नैयायिकरीत्या नोच्यते नैयायिकरीत्या चेत् केवल आत्मस्वरूपज्ञानम् इति किञ्चित् नास्त्येव नैयायिकरीत्या चेत् केवलम् आत्मस्वरूपज्ञानम् इति किञ्चित् नास्त्येव सुखदुःखे समये कृत्वा इत्यादीनां कथा अन्या तत्र सुखं जायते न जायते इति न तस्यापि सुखं जायते दुःखं जायते ज्ञानिनोपि परन्तु सुखेन वा दुःखेन वा तस्य उद्वेगो न भवति इत्यर्थः सुखं जायताम् स्थितप्रज्ञस्य का स्थितिः इत्युक्ते स्थितप्रज्ञस्य का भाषा इति गीतायाम् अस्ति तत्र प्रविष्टं चेत् अन्यत्र गच्छति सुखं जायतां परन्तु सुखे जाते सति अस्माकं यथा तत्र कश्चन उद्वेगो भवति खलु दुःखं जातं चेत् तद् ज्ञानिनां न भवति तत् सुखं जायतां क्लेशो नास्ति सः अन्यो विषयः तत्र न प्रविशामि इदानीम् एवं सुखदुःखे समये कृत्वा इत्युक्ते सुखम् अस्ति दुःखमपि अस्ति परन्तु तयोः तत्पश्चात् तत्र उद्वेगो न जायते इति कृत्वा सुखज्ञानं नास्ति इति न ताडने कृते दुःखं क्लेशः जायते परन्तु तेन प्रतिक्रिया न भवति तथा अभिप्रायः इदानीम् अग्रे गच्छामः एवञ्च अभावप्रत्यक्षं प्रति किं कारणमिति पृष्टे चक्षुस्संयुक्तविशेषणता तत्र एवं योजनीयं भूतले चक्षुस्संयुक्ते अभावप्रत्यक्षं चेत् चक्षुस्संयुक्तविशेषणता चक्षुस्संयुक्तसमवेते अभावप्रत्यक्षं चेत् इत्युक्ते चक्षुस्संयुक्तसमवेतं भवति रूपं गन्धाभाववत् इति प्रत्यक्षं चेत् चक्षुस्संयुक्तसमवेतविशेषणता चक्षुस्संयुक्तसमवेतसमवेते अभावप्रत्यक्षम् इत्युक्ते रूपत्वं गन्धत्वाभाववत् इति किमपि किमपि भवति तत्र सर्वत्र किं कर्तव्यं चक्षुस्संयुक्तं वा तर्हि चक्षुस्संयुक्तविशेषता चक्षुस्संयुक्तसमवेतं समवेते अभावः कुत्र गृह्यते इति चिन्तनीयम् अभावः चक्षुस्संयुक्ते पदार्थे अभावो गृह्यते चेत् चक्षुस्संयुक्तविशेषणता चक्षुस्संयुक्तसमवेते पदार्थे अभावो गृह्यते चेत् चक्षुस्संयुक्तसमवेतविशेषणता चक्षुस्संयुक्तसमवेतसमवेते पदार्थे अभावो गृह्यते चेत् समवेतसमवेतविशेषणता अत्यन्तं सुलभम् एवं रीत्या सर्वत्र स्वयमेव योजनीयम् इति तत् त्यजामि अनन्तरं मध्ये इदम् अस्य विचारः इतः परं पृष्ठतः गच्छामः योग्यानुपलब्धिविचारः ह्यः एव जातः स एव विचारः अग्रे अवशिष्यते इतः परम् एका कारिका पूर्वमस्ति तद्विषये वक्तव्यं तदुक्त्वा इदम् अयं भागः परिसमाप्यते अनन्तरं चायपानार्थं विरामः तदनन्तरम् अलौकिकसन्निकर्षविषये वक्तव्यम् इदानीं भवन्तः 58 कारिकां स्वीकुर्वन्तु ज्ञानं यन्निर्विकल्पाख्यं तदतीन्द्रियमिष्यते तदपि वक्तव्यं खलु ज्ञानं यन्निर्विकल्पाख्यं तदतीन्द्रियमिष्यते महत्त्वं षड्विधे हेतुरिन्द्रियं करणं मदम् इत्यस्ति इदं ज्ञायते खलु सविकल्पकज्ञानं निर्विकल्पकज्ञानम् इति द्वेधा अस्ति कः भेदः अनयोः सप्रकारकं ज्ञानं सविकल्पकं निष्प्रकारकं ज्ञानं निर्विकल्पकम् इति उच्यते तत्र निर्विकल्पकज्ञानस्य विषये कश्चन विशेषः निर्विकल्पकज्ञानम् अतीन्द्रियं भवति इति उच्यते अतीन्द्रियं भवति इत्युक्ते कोऽर्थः इन्द्रियेण ग्रहीतुं न शक्यते सविकल्पकज्ञानम् इन्द्रियेण ग्रहीतुं शक्यते निर्विकल्पकज्ञानम् इन्द्रियेण ग्रहीतुं न शक्यते इति ग्रन्थस्य अभिप्रायः तत्र प्रथमतः इदं चिन्तनीयं सविकल्पकज्ञानम् इन्द्रियेण ग्रहीतुं शक्यते वा सविकल्पकज्ञानम् इन्द्रियेण ग्रहीतुं शक्यते इत्यस्य कः अर्थः पश्यन्तु सविकल्पकज्ञानस्य उदाहरणम् इदं पुस्तकम् इति सविकल्पकज्ञानं नाम सप्रकारकं ज्ञानम् इदं पुस्तकम् इति ज्ञानं सप्रकारकं ज्ञानं वा कः तत्र प्रकारः पुस्तकत्वं प्रकारः पुस्तकं विशेष्यं तर्हि पुस्तकत्वप्रकारकपुस्तकविशेष्यकज्ञानमिदं भवति तस्मात् इदं सप्रकारकं ज्ञानं समीचीनम् इदं ज्ञानम् इन्द्रियेण गृह्यते वा ज्ञानम् इन्द्रियेण गृह्यते वा इति अहं पृच्छामि सम्यक् ज्ञातव्यं
पुस्तकम् इन्द्रियेण गृह्यते इति अस्माभिः ज्ञायते एव। पुस्तकेन सह चक्षुसंयोगो भवति। इदं पुस्तकम् इति ज्ञानम् आत्मनि उत्पद्यते। इतः परं ज्ञानं चक्षु केनचित् इन्द्रियेण गृह्यते वा? ज्ञानम् इन्द्रियेण गृह्यते वा? किं किम् इन्द्रियं ज्ञानं ग्रहीतुं शक्यते वा इन्द्रियेण इति? पुस्तकं ग्रहीतुं शक्यते भोः, ज्ञानं ग्रहीतुं शक्यते वा? मनसा गृह्यते इति उच्यतां। चक्षुषा ज्ञानं गृह्यते इति न वदामि। चक्षुरिन्द्रियेण पुस्तकं गृह्यते। पुस्तकज्ञानम् आत्मनि जायते। तत् केन गृह्यते? मनस्संयुक्तसमवायेन। मनस्संयुक्तः भवति आत्मा। आत्मनि समवायसम्बन्धेन ज्ञानमस्ति। तर्हि मनस्संयुक्तसमवायरूपेण सन्निकर्षेण ज्ञानं गृह्यते। समीचीनं? तर्हि मनस्संयुक्तसमवायेन ज्ञानं गृह्यते इति यदुच्यते तत् सविकल्पकज्ञानस्यैव सम्भवति। निर्विकल्पकज्ञानं मनस्संयुक्तसमवायेनापि ग्रहीतुं न शक्यते। निर्विकल्पकज्ञानं प्रत्यक्षज्ञानमेव, परन्तु निर्विकल्पकविषयकं प्रत्यक्षं न भवति इत्यर्थः। निर्विकल्पकज्ञानम् ఈజ్ ఈక్వల్ టు ప్రత్యక్షజ్ఞానం. సమ్యక్. నిర్వికల్పకజ్ఞానం ప్రత్యక్షజ్ఞానమేవ. निर्विकल्पकज्ञानं परोक्षज्ञानं वा प्रत्यक्षज्ञानं वा इति पृष्टे निर्विकल्पकज्ञानं प्रत्यक्षज्ञानम् इति वक्तव्यं। परन्तु निर्विकल्पकज्ञानं प्रत्यक्षीकर्तुं शक्यते वा इति पृष्टे सः अन्यः विषयः। निर्विकल्पकज्ञानवान् अहम् इति प्रत्यक्षं न भवति इत्यर्थः। इदमेव निर्विकल्पकविषयकप्रत्यक्षं तन्न भवति इत्यर्थः। इदं पुस्तकम् इति चक्षुरिन्द्रियेण दृष्टे सति पुस्तकविषयकज्ञानवान् अहम् इति यथा सविकल्पकविषयकं प्रत्यक्षं जायते तद्वत् निर्विकल्पकज्ञानविषये प्रत्यक्षज्ञानं न भवति। तस्मात् निर्विकल्पकज्ञानम् इति किञ्चित् अस्ति इति कथं ज्ञायते? तर्हि अनुमानेन ज्ञायते। निर्विकल्पकज्ञानम् इति किञ्चित् ज्ञानम् अस्ति इति अस्माभिः प्रत्यक्षेण अवगन्तुं न शक्यते, किन्तु निर्विकल्पकज्ञानम् इति किञ्चित् ज्ञानम् अस्ति इति तु अनुमीयते, अनुमानेन ज्ञायते। किं तदनुमानं? तदुच्यते चक्षुस्संयोगाद्यनन्तरं घट इत्याकारकं घटत्वादिविशिष्टं ज्ञानं न सम्भवति। न सम्भवति इति वदति। सम्भवति इति खलु उक्तं एतावत्पर्यन्तं। चक्षुस्संयोगाद्यनन्तरं घट इत्याकारकं ज्ञानं घटत्वादिविशिष्टं ज्ञानं न सम्भवति। पङ्क्ति शोधनीया वा? सम्भवति इति शोधनीयं वा? न, यतोहि न सम्भवति वस्तुगत्या। चक्षुसंयोगः अनया कूप्या सह चक्षुसंयोगो जातः। चक्षुसंयोगे सति झटिति इयं कूपी इति ज्ञानं जायते इति अस्माभिः चिन्तितं, तथा न। इयं कूपी इति सविकल्पकज्ञानं खलु। सविकल्पकज्ञानं विशिष्टज्ञानं भवति। विशिष्टज्ञानं नाम किं? विशेषणविशिष्टं ज्ञानमित्यर्थः। इयं कूपी इति एकं ज्ञानम्। अत्र कूपीत्वं प्रकारः, प्रकारो नाम विशेषणं। तर्हि कूपीत्वविशिष्टं किञ्चित् द्रव्यं दृश्यते अत्र। इदं पुस्तकं, कूपी मास्तु, इदं पुस्तकं, पुस्तकत्वविशिष्टं द्रव्यम् एकं दृश्यते। तर्हि इदं पुस्तकम् इति ज्ञानं विशिष्टज्ञानं भवति। पुस्तकत्वं विशेषणं, पुस्तकं विशेष्यं। तर्हि पुस्तकत्वविशिष्टपुस्तकविषयकम् इदं ज्ञानं भवति। तत्र कश्चन नियमः अस्ति, विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम्। इदं पुस्तकम् इति एकं विशिष्टज्ञानम्। अत्र विशेषणं किं? पुस्तकत्वं विशेषणं। तर्हि विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणं चेत् कारणं पूर्वमपेक्षते खलु। तर्हि तदेव उच्यते चक्षुरिन्द्रियेण पुस्तकस्य संयोगे जाते झटिति इदं पुस्तकम् इति विशिष्टज्ञानं न जायते, मध्ये विशेषणज्ञानमपेक्षते। तर्हि किं वक्तव्यं? प्रथमतः पुस्तकत्वज्ञानं भवति, अनन्तरं पुस्तकत्वविशिष्टपुस्तकज्ञानं भवति इति वक्तव्यं। विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इत्यस्य कः अस्ति? तत्र अहं पुस्तकं स्वीकृत्य उपविशामि, पुस्तकवान् अयं पुरुषः इति एकं ज्ञानं युष्माकं जायते। पुस्तकज्ञानं भवतां नास्ति चेत् पुस्तकवान् अयं पुरुषः इति ज्ञानं भवति वा? न भवति। तदेव उच्यते विशेषणज्ञानं विना विशिष्टज्ञानं न भवति। विशेषणं नैव ज्ञायते, परन्तु विशिष्टं ज्ञायते इति वक्तुं न शक्यते। विशेषणं न ज्ञायते चेत् विशिष्टं ज्ञातुं न शक्यते। प्रकृते किं जातम् इत्युक्ते कश्चन क्लेशः। पुस्तकत्वं विशेषणं, पुस्तकत्वं प्रथमतः ज्ञातव्यम्, अन्यथा पुस्तकत्ववान् इदं पुस्तकत्ववत् इदम् इति ज्ञानं न भवति।
तस्मात् इन्द्रियसन्निकर्षः प्रथमं किं करोति इत्युक्ते पुस्तकत्वज्ञानं जनयति इति वक्तव्यं। पुस्तकत्वज्ञानं जनयति। तर्हि पुस्तकत्वज्ञानं यदस्ति तद् निर्विकल्पकं वा सविकल्पकं वा तदपि एकं सविकल्पकज्ञानं चेत् तस्यापि पुनः पूर्वम् एकं विशेषणज्ञानं भवति, विशेषणज्ञानं तदपि पुनः विशेषणज्ञानम् इति कः दोषः? अनवस्था भवति। इदं पुस्तकम् इति विशिष्टज्ञानं, तस्य कारणीभूतं विशेषणज्ञानं किं? पुस्तकत्वज्ञानं। तदपि एकं विशिष्टज्ञानं यदि स्यात् तर्हि तस्यापि पुस्तकत्वज्ञानस्यापि पूर्वम् अन्यदेकं ज्ञानम् इति वक्तव्यम्। इति क्लेशः भवति, अनवस्था भवति। तदा तत्र स्टाप् कर्तव्यं। तस्मात् किं कृतम् इत्युक्ते नैयायिकैः अनुमानं कृतं पुस्तकत्वज्ञानं निर्विकल्पकमेव। निर्विकल्पकमेव इत्युक्ते पुस्तकत्वे अन्यः कश्चन प्रकारो नास्ति, विशेषणं नास्ति। तस्मात् किं जातम्? इन्द्रियेण पुस्तकसंयोगे जाते पुस्तकत्वप्रकारकज्ञानं न, पुस्तकत्वविषयकम् एकं ज्ञानं जायते। पुस्तकत्वमेव विषयः, एतादृशम् एकं ज्ञानं जायते इति वा पश्यामः। एकमेकं ज्ञानम् एवं ज्ञानं जायते इति वक्तव्यम्। इदं निर्विकल्पकज्ञानं, तस्य स्वरूपम् अग्रे वदिष्यति। कदा समापनीयं सर? किञ्चित् 5 निमेषेषु 10 निमेषेषु अहम् इमं भागं समापयामि। चक्षुसंयोगाद्यनन्तरं घट इत्याकारकं घटत्वादिविशिष्टं ज्ञानं न सम्भवति। पूर्वं विशेषणस्य ज्ञानाभावात् विशिष्टबुद्धौ विशेषणज्ञानस्य कारणत्वात् तथा च प्रथमतो घटघटत्वयोर्वैशिष्ट्य अनवगाह्येव ज्ञानं जायते। इदमेव निर्विकल्पकज्ञानं। तत्र घटत्वमात्रं विषयकं ज्ञानं जायते इदं न इति न। घटत्वं घटश्च विषय एव, परन्तु तयोः सम्बन्धो न ज्ञायते। इदमेव निर्विकल्पकज्ञानं। घटत्वं प्रथमतः चक्षुषा पुस्तकसंयोगे जाते अथवा घटसंयोगे जाते घटत्वं ज्ञायते, घटोपि ज्ञायते, परन्तु घटत्वघटयोः सम्बन्धो न ज्ञायते। तदा किं भवति? घटत्वम् एवं तिष्ठति, घटः एवं तिष्ठति, तस्य आकारोपि न वक्तव्यः। किम् आकारकं तद् ज्ञानम् इति पृष्टे न वक्तव्यम्। एतादृशं ज्ञानं जायते। तदेव उक्तं प्रथमतः घटघटत्वयोः वैशिष्ट्य अनवगाह्येव ज्ञानं जायते। घटघटत्वयोर्ज्ञानं जायते इत्युक्ते घटघटत्वे इति समूहालम्बनज्ञानमिति न। तर्हि तत् विशिष्टावगाह्यज्ञानमेव। तथा न, केवलं घटं घटत्वं च विषयीकरोति, घटत्वघटयोः सम्बन्धं न विषयीकरोति। तादृशम् एकं ज्ञानं जायते। इदमेव निर्विकल्पकज्ञानम् इत्युच्यते। तर्हि निष्प्रकारकं ज्ञानं भवति वा इत्युक्ते भवति। यतोहि घटत्वं प्रकारविधया न भासते। घटत्वं भासते, परन्तु घटे भासते इति वक्तुं शक्यते वा? यतोहि तयोः सम्बन्धो न गृह्यते। तस्मिन् ज्ञाने घटत्वं विषयः, घटश्च विषयः, परन्तु घटघटत्वयोः सम्बन्धो न विषयश्चेत् घटत्वं भासमानमपि घटे प्रकारः इति वक्तुं न शक्यते। तस्मात् घटः घटत्वं भासमानमपि प्रकारविधया भासते इति वक्तुं न शक्यते। तस्मात् निष्प्रकारकं ज्ञानम्। एवञ्च निष्प्रकारकं ज्ञानं निर्विकल्पकम् इत्यस्य अर्थः एवं ज्ञातव्यः। इदमेव घटत्वम् अग्रे विशिष्टज्ञाने प्रकारीभूय भासते। इदमेव घटत्वम् अग्रे जायमाने विशिष्टज्ञाने प्रकारीभूय भासते। तदेव घटत्वम् इदानीं निर्विकल्पकदशायां केवलं भासते। अनुभवविरोधकः तदा एव ज्ञानम्। अनुभवविरोधो न भवति, यतोहि सूक्ष्मे मध्यस्थक्षणे एकं निर्विकल्पकज्ञानं न उत्पन्नम् इति कश्चन अनुभवः अस्ति वा? तथा नास्ति। किं तदेव भवतः तादृशः अनुभवः यदा जायते तदा सविकल्पकज्ञानम् उत्पन्नमेव। तस्य सविकल्पकज्ञानस्य पूर्वं कश्चन सूक्ष्मः क्षणः कल्पनीयः। तस्मिन् क्षणे सः क्षणोपि भवता न ज्ञातुं शक्यते सूक्ष्मत्वात्। सः क्षणः ज्ञायते, परन्तु तस्मिन् क्षणे एकतादृशं ज्ञानं मया न अनुभूतं चेत् अनुभवविरोधः। इदानीम् अनुभवविरोधो नास्ति, यतोहि सः सूक्ष्मः क्षणः एव भवता न ज्ञायते, यस्मिन् क्षणे निर्विकल्पकज्ञानम् उत्पन्नं। तस्मात् विशेषणज्ञानं विशिष्टज्ञानं प्रति कारणमिति कार्यकारणभावः अस्ति खलु। यदि अयं कार्यकारणभावः प्रामाणिकः तर्हि अवश्यं निर्विकल्पकज्ञानं पूर्वं जायते इति वक्तव्यम्। अन्यथा अयं कार्यकारणभावः योजयितुं न शक्यते इति कृत्वा
तथा अङ्गीक्रियते इति अतएव अनुमानेन निर्विकल्पकज्ञानं साध्यते नैयायिकैः सूक्ष्मः क्षणः न ज्ञायते यथा शतपत्रवेधन्यायस्थले यथा भवति पृथ्वी एवञ्च तथा न जायते इति वक्तुं न शक्यते अस्माभिः एवञ्च इदमेव निर्विकल्पकज्ञानम् इति उक्तं तत्र प्रथमतः घटघटत्वयोर्वैशिष्ट्य अनवगाह्येव ज्ञानं जायते तदेव निर्विकल्पकं तच्च न प्रत्यक्षं निर्विकल्पकज्ञानं प्रत्यक्षीकर्तुं न शक्यते किमर्थं न शक्यते इत्युक्ते ज्ञानं प्रत्यक्षीकर्तव्यं चेत् तत् सविकल्पकं भवेत् अवश्यं सविकल्पकज्ञानं मम उत्पन्नं चेदेव मम ज्ञानम् उत्पन्नम् इति अहं ज्ञातुं शक्नोमि मम किञ्चित् ज्ञानम् उत्पन्नम् इति कदा अहं जानामि इत्युक्ते तत् सविकल्पकज्ञानम् उत्पन्नं चेदेव जानामि निर्विकल्पकज्ञानम् उत्पन्नं चेदपि तद् उत्पन्नम् इति मया प्रत्यक्षीकर्तुं न शक्यते इति वदति किमर्थं तथा इत्युक्ते तत्र कारणमुच्यते तथा हि इत्यनेन ज्ञानस्य प्रत्यक्षं नाम किं भवति तदा अनुव्यवसायः इति उच्यते प्रथमतः इदं पुस्तकम् इति व्यवसायात्मकं ज्ञानम् इति शब्दः अनन्तरं पुस्तकविषयकज्ञानवान् अहम् इति इदमेव ज्ञानज्ञानम् अनुव्यवसायः इत्युच्यते अनुव्यवसायश्च ज्ञानज्ञानं खलु ज्ञानज्ञानम् अनुव्यवसायः तत्र कः विशेषः विशिष्टवैशिष्ट्यावगाहि ज्ञानम् इत्युच्यते इदं विशिष्टवैशिष्ट्यावगाहि ज्ञानं यथा विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति कश्चन कार्यकारणभावः उक्तः तद्वत् विशिष्टवैशिष्ट्यावगाहि ज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणम् इति अपरः कार्यकारणभावो वर्तते सः कार्यकारणभावः यतः वर्तते अत एव निर्विकल्पकज्ञानं प्रत्यक्षीकर्तुं न शक्यते सविकल्पकज्ञानमेव प्रत्यक्षीकर्तुं शक्यते इति तद्विषये किञ्चित् उक्त्वा अहम् इमं भागं समापयामि पुस्तकं न उद्घाट्यते तत्र पङ्क्तियोजनाय समयो नास्ति इमं कार्यकारणभावं प्रथमतः बोधयामि किमुक्तं विशिष्टवैशिष्ट्यावगाहि ज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणम् इत्यर्थम् इति कार्यकारणभावः इदं सुलभं शब्दे एव क्लेशः युष्माभिः परामर्शः ज्ञायते कः परामर्शस्य आकारः कः व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः इत्युक्ते वह्निव्याप्य धूमवान् अयं पर्वतः खलु वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानं परामर्शः तत्र इदम् एकं विशिष्टवैशिष्ट्यावगाहि ज्ञानं भवति विशिष्टस्य वैशिष्ट्यं विषयीकरोति इत्यर्थः विशिष्टस्य इत्युक्ते विशेषणमेव विशिष्टं भवति इत्यर्थः तावदेव यस्मिन् ज्ञाने विशेषणमेव एकं विशिष्टं तदा तद् ज्ञानं विशिष्टवैशिष्ट्यावगाहि ज्ञानं भवति यथा पश्यन्तु वह्निव्याप्य धूमवान् अयं पर्वतः अस्मिन् ज्ञाने विशेष्यं किं पर्वतः विशेष्यं पर्वते विशेषणं किं धूमः वह्निव्याप्य धूमवान् अयं पर्वतः पर्वते साक्षात् विशेषणं किं धूमः पर्वते विशेषणं समीचीनं पर्वतः विशेष्यं पर्वते विशेष्ये साक्षात् विशेषणं किं धूमः विशेषणं धूमवान् अयं पर्वतः किं केवलधूमः विशेषणं वा न वह्निव्याप्य धूमवान् इति खलु उच्यते तर्हि वह्निव्याप्तिविशिष्टधूमः खलु विशेषणं तर्हि पर्वते विशेष्ये यत् विशेषणं धूमः सः कीदृशधूमः वह्निव्याप्यधूमः तर्हि धूम एव एकः विशिष्टपदार्थः एवञ्च विशिष्टस्य वैशिष्ट्यम् अस्मिन् ज्ञाने विषयः भवति वह्निव्याप्तिविशिष्टस्य धूमस्य पर्वते वैशिष्ट्यम् अनेन ज्ञानेन विषयीक्रियते तर्हि इदं विशिष्टवैशिष्ट्यावगाहि ज्ञानम् इत्युच्यते शब्दस्य अर्थः अवगतः विशिष्टस्य वैशिष्ट्यम् अवगाहते इति शब्दः अवगाहते इत्यस्य विषयीकरोति इत्यर्थः इदं ज्ञानं विशिष्टस्य वैशिष्ट्यं विषयीकरोति तादृशम् इदं ज्ञानं भवति अस्य ज्ञानस्य किं कारणम् इति पृष्टे विशेषणतावच्छेदकप्रकारकज्ञानं कारणं विशेषणतावच्छेदकप्रकारकज्ञानं कारणम् इत्युक्ते कोऽर्थः विशेषणतावच्छेदकं प्रकारः यस्मिन् ज्ञाने तादृशं ज्ञानं कारणं शब्दस्य अर्थः युष्माभिः शनैः उपविश्य परिशीलनीयः वेगेन उच्यते चेत् क्लेशः एव तथापि समयो नास्ति इति कृत्वा वेगेन उच्यते पश्यामः इदानीं वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानं
अत्र विशेष्यः भवति पर्वतः, विशेषणं भवति धूमः, धूमे विशेषणता वर्तते, विशेषणतावच्छेदकं नाम किं? विशेषणे यत् विशेषणं तद् विशेषणतावच्छेदकम् इत्युच्यते। विशेषणे यत् विशेषणं तद् विशेषणतावच्छेदकम्। इदानीं विशेषणं किं? धूमः। पर्वतः विशेष्यः, पर्वते विशेषणं धूमः, धूमे किं विशेषणं? वह्निव्याप्तिः। वह्निव्याप्तिविशिष्टधूमः खलु, तर्हि वह्निव्याप्तिः धूमे विशेषणं, तर्हि वह्निव्याप्तिः विशेषणतावच्छेदकं भवति। एवञ्च विशेषणतावच्छेदकं विशेषणतावच्छेदकप्रकारकज्ञानं नाम किं? यस्मिन् ज्ञाने विशेषणतावच्छेदकं प्रकारविधया भासते तादृशं ज्ञानं विशेषणतावच्छेदकप्रकारकज्ञानं। तत् किं भवति? धूमः वह्निव्याप्यः इति ज्ञानं। धूमः वह्निव्याप्यः इति ज्ञानम्। अस्मिन् ज्ञाने धूमे वह्निव्याप्तिः प्रकारतया भासते, तर्हि विशेषणीभूतः यः वह्निव्याप्तिः, विशेषणीभूता या वह्निव्याप्तिः सा प्रकारविधया भासते। इत्युक्ते कोऽर्थः? धूमः वह्निव्याप्यः इति यः न जानाति तस्य वह्निव्याप्यधूमवान् अयं पर्वतः इति ज्ञानं भवति वा? तदेव उच्यते, तदेव एतादृशशब्देन उच्यते। एवमेव इदं किमर्थम् उक्तम् इत्युक्ते घटविषयकज्ञानवान् अहम् इति खलु अनुव्यवसायस्य आकारः। अयम् अनुव्यवसायः कश्चन विशिष्टवैशिष्ट्यावगाहि ज्ञानम् एकं भवति। इदं वह्निव्याप्यधूमवान् वह्निव्याप्यधूमवान् अयं पर्वतः इतिवत् घटविषयकज्ञानवान् अहम् इति ज्ञानम्। अस्मिन् ज्ञाने विशेष्यं किम्? अहम्। घटविषयकज्ञानवान् अहम्, अन्ते यदुच्यते तद् विशेष्यं। घटविषयकज्ञानवान् अहम्, विशेष्यं भवति अहम्। अहं कः? घटविषयकज्ञानवान्। तर्हि मयि विशेषणं किं? ज्ञानं। तच्च ज्ञानं केवलं ज्ञानवानहम् इति वदामि वा? न, घटविषयकज्ञानवानहं। तर्हि विशिष्टं विशेषणं वर्तते अत्र। अस्मिन् ज्ञाने यत् विशेषणं ज्ञानं तत् किं? घटविषयकज्ञानं, केवलं ज्ञानम् इति न, घटविषयकज्ञानं। घटविषयकज्ञानवानहम् इति खलु ज्ञानं। तर्हि इदं विशिष्टवैशिष्ट्यावगाहि ज्ञानं। तर्हि अस्य कारणं किं? विशेषणतावच्छेदकप्रकारकज्ञानं कारणम्। अत्र पश्यन्तु, अत्र घटविषयकज्ञानवान् अहम् इत्यस्मिन् ज्ञाने अहं पदार्थः विशेष्यः। तस्मिन् विशेषणं किं? ज्ञानं। विशेषणतावच्छेदकं किं? पश्यन्तु, घटविषयकज्ञानवान् अहम् इति खलु। तर्हि घटविषयकज्ञानवान् अहम् इत्यत्र ज्ञानं विशेषणं, विशेषणतावच्छेदकः घटः। विशेषणतावच्छेदकः घटः घटश्चेत् विशेषणतावच्छेदकं घटत्वम् इति वक्तव्यं। विशेषणतावच्छेदकं घटत्वं यस्मिन् ज्ञाने प्रकारः तद् ज्ञानं वक्तव्यम्। इत्युक्ते घटत्वप्रकारकघटविशेष्यकज्ञानं कारणम् इति वक्तव्यम्। अत्र तदेव घटज्ञानं विशेषणं खलु। ज्ञानं विशेषणं। सत्यं सत्यं, घटोपि विशेषणतावच्छेदकः, घटत्वमपि विशेषणतावच्छेदकं। ज्ञानं खलु विशेषणं, विशेषणतावच्छेदकं घटत्वमपि भवति, घटोपि भवति। घटविषयकज्ञानवान् अहम् इत्यस्ति, घटविषयकज्ञानवान् अहम् इत्यस्ति। घटविषयकज्ञानं तत्र विशेषणं, घटविषयकज्ञानं विशेषणं, विशेषणता घटविषयकज्ञाननिष्ठा, विशेषणतावच्छेदकं सर्वोपि विषयः तस्य। घटोपि विषयः, घटत्वमपि विषयः। तर्हि किम् अपेक्षते इत्युक्ते घटत्वप्रकारकज्ञानं पूर्वमपेक्षते। विशेषणतावच्छेदकप्रकारकज्ञानं नाम घटत्वप्रकारकज्ञानम् इत्यर्थः। घटत्वप्रकारकज्ञानस्य कः आकारः? अयं घटः इति। अयं घटः इति घटत्वप्रकारकघटविशेष्यकज्ञानं विना तस्य ज्ञानस्य प्रत्यक्षज्ञानं न भवति इत्यर्थः। निर्विकल्पकज्ञानं घटत्वप्रकारकघटविशेषकं भवति वा? न भवति। तर्हि घटत्वप्रकारकघटविशेषकज्ञानं निर्विकल्पकज्ञानं न भवति इति कृत्वैव निर्विकल्पकज्ञानविषयकः अनुव्यवसायो न भवति। तस्मात् ज्ञानप्रत्यक्षं नाम अनुव्यवसायः खलु। निर्विकल्पकज्ञानं यदा जायते ततः परं ज्ञानवान् अहम् इति अनुव्यवसायो न भवति।
स एव अर्थः निर्विकल्पकज्ञानं प्रत्यक्षीकर्तुं न शक्यते इत्यस्य स एव अर्थः इति। इतः परम् अयं विषयः समाप्तः अत्र। इतः परं ग्रन्थे किमस्ति इत्युक्ते इन्द्रियलक्षणमस्ति। इन्द्रियलक्षणं किं दीपिकायां पठ्यते युष्माभिः। शब्देतर उद्भूतविशेषगुण अनाश्रयत्वे सति ज्ञानकारणमनसंयोगाश्रयत्वम् इन्द्रियत्वम् इति। इन्द्रियत्वं जातिर्नास्ति किन्तु इदमेव इन्द्रियत्वम् इति मणिकारैः लक्षणमुक्तं। तत् दीपिकायां यथा पठ्यते तथैव अत्र व्याख्यानं कर्तव्यं। दलकृत्यादिकं सर्वं विशिष्य उक्तमस्ति। दीपिकायां दलकृत्यं नास्ति, केवलं शब्देतर उद्भूतविशेषगुणानाश्रयत्वे सति ज्ञानकारणमनसंयोगाश्रयत्वम् इति पङ्क्तिः लिखिता। दलकृत्यम् अस्माभिरेव वक्तव्यं। मुक्तावल्यां कः विशेषः इत्युक्ते दलकृत्यं सर्वम् उक्तम् इति मुक्तावल्यां विशेषः। तस्मात् दीपिकायामेव सः विषयः युष्माभिः पठनीयः इति कृत्वा मुक्तावल्याम् अधिकः विषयः तत्र नास्ति। तस्मात् तस्य व्याख्यानं समयोपि नास्ति कृत्वा तस्य व्याख्यानं न क्रियते। कश्चन एकः विषयः तत्र अधिकः अस्ति। किमिति पृष्टम्, आत्मनि अतिव्याप्तिवारणाय खलु शब्देतर उद्भूतविशेषगुणानाश्रयत्वम् इति दलं स्थापितं, तद् अनावश्यकम् आत्मभिन्नत्वं निवेशिताम् इति पृष्टे तन्न, तस्य उपरि एका कोटिः उक्ता। एवमेव निवेशनीयं, यतोहि चर्ममनस्संयोगः ज्ञानसामान्यं प्रति कारणम् इति एकं मतमस्ति। चर्ममनस्संयोगः ज्ञानसामान्यं प्रति कारणम् इति। तर्हि ज्ञानकारणीभूतमनस्संयोगः आश्रयत्वम् इत्युक्ते ज्ञानकारणीभूतः मनस्संयोगो नाम ज्ञानसामान्यकारणीभूतः मनस्संयोगः चर्ममनस्संयोगोऽपि भवति। तदा आश्रयत्वं चर्मणि अस्ति इति कृत्वा चर्मणि अतिव्याप्तिः। ज्ञानकारणमनसंयोगाश्रयत्वम् इन्द्रियत्वम् इति एतावन्मात्रोक्तौ चर्मणि अतिव्याप्तिः स्यात्। तन्मतम् अत्र मुक्तावल्यां पूर्वमेव निरूपितं। चर्ममनस्संयोगः यतोहि सुषुप्तौ पुरीतन्नाड्यां मनसः प्रवेशे चर्म तत्र नास्ति। पुरीतन्नाड्यां चर्ममनस्संयोगो नास्ति। आत्ममनस्संयोगः कारणम् इत्युक्ते क्लेशो भवति। आत्ममनस्संयोगः तत्रापि अस्ति खलु, पुरीतन्नाड्यां क्लेशो भवति। अतः चर्ममनस्संयोगः ज्ञानसामान्यं प्रति कारणम् इति एकं मतं स्थापितं। पुरीतन्नाड्यां चर्म नास्ति इति कृत्वा वारणं क्रियते। तथा स्थिते किं जातं, ज्ञानकारणीभूतमनस्संयोगः इत्युक्ते चर्ममनस्संयोगोऽपि भवति। तदाश्रयत्वं चर्मणि अस्ति इति कृत्वा तत्र अतिव्याप्तिः। तस्य वारणं कर्तव्यं चेत् आत्मभिन्नत्वनिवेशमात्रेण न सम्भवति, किन्तु शब्देतर उद्भूतविशेषगुणानाश्रयत्वम् इति दलं निवेशनं। तन्निवेशे तु नातिव्याप्तिः। यतोहि शब्देतरे ये उद्भूतविशेषगुणाः तद् आश्रयत्वमेव चर्मणि अस्ति, न तु अनाश्रयत्वम् इति वारणं कर्तुं शक्यते इति कश्चन अधिको विशेषः मुक्तावल्याम् अस्ति। अन्यत् सर्वं दीपिकायां यदस्माभिः पठ्यते तदेव। अतः पुनः व्याख्यानं कृत्वा युष्माकं जामितां न जनयामि, समयोपि नास्ति इति उपसंह्रियते। वेगेन चायपानं कृत्वा आगच्छन्तु। अलौकिकसन्निकर्षः इति महान् विषयः अवशिष्यते। अवश्यम्। Recording stopped.